सीतापदे राम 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 राम। श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद। जय जानिकांत स्मरण जय जय राम राम। आंजनेय स्वामी की जय। இந்த அஜாமிட பாக்கியானம் 3வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். அடுத்தது 6வது ஸ்கந்தத்தில் 3வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். ஸ்ரீமத் பாகவதத்தில் 4வது அத்தியாயம் பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவதே षष्ठस्कन्धे अध चतुर्थ अध्यायः। राजोवाच देवासुराणां सद्भव नागानां वृतपक्षिणां सामासिकस्तया प्रोक्तो यस्तु स्वयंभुवन्तर्हे तशैव व्यासभिच्छामि ज्ञातुं ते भगवान् यदा अनुसर्गं यया शक्त्या ससज्ज भगवान् परः स्वदुवाच इति सम्प्रश्नमाहन्य राजर्षिर्बाधरायिनिः प्रदिनन्त्य महायोगी जगादमुनिसत्तमाः। शेषुवाच यदा प्रचेत सपुत्र दश प्राचीनबर्हिषः अन्धसमुद्राद् उन्मग्ना तातृशस्काम त्रमेवृतां श्रमेभ्य कृत्यमाणस्तः तपोदीवेदमन्यवः मुखदः वायुमग्निं च ससृजस्तद्दिदक्षया ताभ्यं निर्दह्यमाणां स्तान् उपलभ्य पुरद्वः राजोवाच महान् सोमो मृत्युं रसमयन्निव मातृमेभ्य महाभाग दीनेभ्य द्रोक्तमर्हद विवर्तयिष्यायेषु योऽयं प्रजानां पदगे स्मृतः अहो प्रजापतिपतिर्भगवान् हरिरव्ययः वनस्पतिन्वोषधिश्च ससर्जोज्जमिषं विभुः अन्नं शरणमाचर यश्यपदः पादचारिणाम् अहस्तहस्तयुक्तानां त्रिपदं च चतुष्पदः योऽयं च द्वित्रान् वादिष्ट देवदेवेन चाणकाः प्रजासर्गाय हि कथम वृक्षान् निर्दक्तुमर्हत् आदिष्टद सदा मार्गमकोपं यच्छद दीपिदम पित्रा पितामहेनाभिचष्टं पितामहिः लोकानां पितरौ बन्धुः दृशः भक्ष्मस्त्रियापतिः पतिप्रजानां भिक्षुणां गृह्यज्ञानाम् बुधसुहृत् अन्तदेहेषु बोधानाम् आत्मः आस्ते हरिरीश्वरः सर्वं तद्दृष्ट्यमाईक्षत्वम् एवं वस्तोषितो ह्यसौ यः समुत्पतितं देह आकाशान् मन्यो उल्पणम् आत्मजिज्ञासिका यच्चेत् स गुणान् अधिवर्तते अलं दत्ते त्रमेद्दिनैः किलानां शिवमस्तवः वार्षिह्येषा बलाकन्यः पत्नीत्वेः प्रतिगृह्यतां या आमन्त्र्य वरारोहं कन्याम् अप्सरसीं नृप सोमराज एव तत्पदे धर्मेणो उभयेमिरे देप्यस्तस्यं समभवत् दक्ष प्राचेतसकिलं समभवत् दक्षः प्राचेतसकिल यस्य प्रजा विसर्गेन लोक आपरितास्त्रयः यदा ससज्जबोधनेः दक्षो दुहितृवत्सलः द्वेतसा मनसा सैव तन्ममावहित शृणु मनसैव असृजत् पूर्वं प्रजापतिरिमा प्रजाः देवासुरमनुष्यादीन् नवस्थलजलोगसः तमब्रह्मिदमालोक्यः प्रजासर्गं प्रजापतिः विन्ध्यापादान् उपवर्ज्य स्वाचरत् दुष्करं तपः तत्राकमर्षणं नाम तीर्थं पापहरं परम् उपस्पृश्यानुसपनं तपसादोषयत् हरिं हस्तशित् हंसगुह्येन भगवन्तमदोक्षजं दुःख्यं तदाभिदास्यामि हस्यादुष्यत् यदो हरिः। प्रजापतिर्वाच नमः पराय अविदिता अणुबोधये गुणत्रयाभासनिमित्तपन्तवे अतुष्टदाम्ने गुणतत्त्वबुद्धिभिर्निवृतमानाय तते स्वयंभुवे न यस्य सख्यं पुरुषो अवेदि सख्युः सः वसन् संवसत पूर्वे अस्मिन् गुणो यदा गुणिनोः व्यक्तदृष्टिस्तस्मै महेशाय नमस्करोमि देहो आसवो अक्षमणवः बोधमात्रः नात्मानमन्यमच्च विदु परं यत् सर्वं पुमान् वेद गुणं तज्ञो न वेदः सर्वज्ञम् अनन्तमीडे यदोपरामो मनसो नाम रूपस्वरूपस्य दुष्टस्मृति सम्प्रमोषात् ईयते केवलया स्वसंस्थयः हंसाय तस्मै शुचि सद्मने नमः मणेशिनान्तर्हतिः सन्निवेशितं शक्तिभिर्नवभिश्च त्रिवृत्भिः वक्निं यदा तारणे पञ्चदस्यं मनीषया निष्कर्षन्ति गूढम सवै ममाशेष विशेषमाया निषेध निर्वाण सुगानुभूतिः स सर्वनामा स च विस्वरूपः प्रसीदताम् अनिरुक्त आत्मशक्तिः यन्निरुक्तम वचसा निरूपितम दियाक्षभिर्वा मनसा बोधः यस्य मा बोधस्वरूपं गुणरूपं हि तत्तत् सवैः गुणापाय विसर्गलक्षणः यस्मिन् यदो येन च यस्मै यद्यो यतः कुरुते कार्यते अवच कार्यते च परावरेशं परमं प्राक् प्रसिद्धं तत् ब्रह्म तथेतुरनन्यदेकं यच्छक्तयो वदतां
वादिनां महि विवाद संवाद भवन्ति कुर्वन्ति चैषां मोहरात्ममोहं तस्मै नमो अनंत गुणाय भूम्ने अस्तिदि नास्तिदि च वस्तुदिष्टयोर् एकस्तयोर् भिन्न विरुद्ध धर्मयोः अवेक्षितं किंचन योग सांख्ययोः समं परं क्षणगोलम बृहत् तत् यो अनुग्रहार्थं भजतं पादमूलम् अनामरूप भगवान् अनन्तः नामानि रूपाणि च जन्मकल्पभिर्भेजेत्स मह्यम परम प्रसीदतु य प्राकृतज्ञानपते जना नम यथाशयं देहगतो विपादि यथा निर्लपार्थिवमाश्रितो गुणमन् स ईश्वरो मे कुरुदान् मनोरथम्। शिशुवाच इदिस्तदा संस्तवतः स तस्मिन् अहमर्षणे आविरासत्य गुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुवर्णांसे प्रलम्बाष्टमहाभुजः चक्रसङ्गासी चर्मेषु धनुपाशगदाधरः पीतवासौ गणश्यामः प्रसन्नवदनेक्षणः वनमालानिबीताङ्गो लसच्छे वत्सकौस्तुभः महाकिरीटखड्गः स्फुरन्मकरकुण्डलः काञ्चाङ्गुलीय वलयनूपुराङ्गदभूषितः त्रैलोक्यमोहनं रूपं बिभ्रत् त्रिभुवनेश्वरः ऋतो नारदानन्दात्यैः पार्षदैः सूर्योतपैः स्तूयमाण अनुकायद्भिः सिद्धगन्धर्वचारणैः रूपं तन्महदाश्चर्यं विचक्ष्याघद सात्वसः अनामदण्डवत् भूमौ प्रहृष्टात्मा प्रजापतिः न किञ्चिनोदितुम् अशगत् प्रयामुदा आपरितं मनोद्वारिर्हृदिन्यः इव निर्जरैः तं तथा वणतं भक्तं प्रजाहामं प्रजापतिं चेत्तज्ञः सर्वभूतानाम् इदमाह जनार्दनः। श्रीभगवानुवाच प्राचेतस महाभागः संसिद्धस्तवसा भवान् यच्छत्तया मत्परया मयि भावं परं गतः प्रीताहं ते प्रजानाद यत्ते अस्यद्ब्रह्मणं तपः ममेश गामो दानम यत् भूयासुर्विभूतयः ब्रह्म भवो पपन्तश्च मणवो विभूतेश्वराः विभूतयो मम ह्यतः बोधानं बोधिहेतवः तवो महे हृदयं ब्रह्मस्तनुर्विद्या क्रिया आकृतिः अङ्गाणि हृदवो जाता धर्म आत्मा सवत्सरः अहम एवासमेव अक्रेणान्यत् किञ्चनान्तरं बहिः संख्यानमात्रमव्यक्तं प्रसुप्तमिव विस्फुटः मयि अनन्तगुणे अनन्तेः गुणदः गुणविग्रहः यदा आसीत् ततः एवात्यः स्वयंभुः समभूतजः स वै यथा महादेव मम विद्योद्ब्रह्मितः मेने किलम् इवात्मानम् उच्यतः सर्गकर्मणि आदमे अभिहितो देवस्तवो आदप्यत दारुणं नवविश्वसुजो युष्मान् येनादौ असृजत् विभुः एषा पञ्चजनस्याङ्कदुहिता वै प्रजापतेः अहिग्नि नाम पत्नीत्वेः प्रजेशा प्रतिगृह्यतां वदनं व्यवायधर्मस्त्वं प्रजासर्गमेवं पुनः वदनं व्यवायधर्मिण्यां भूरिशः भावयिष्यसि तत्त्व अधस्तात् प्रजः सर्वः मिथुने भूय मायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिं। श्रीशुवाच इत्युक्त्वा भगवान् विश्वबाणः स्वप्नोपलब्धः तत्रैव अन्तर्तते हरिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चतुर्थोऽध्यायः। श्रीहरि नमः शरणं शरणं गोविगार्जुनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम आञ्जनेय स्वामी की जय। अथ पञ्चमोऽध्यायः। श्रीशुवाच तस्यां स पाञ्चजन्या वै विष्णुमायो विब्रह्मितः हर्यस्व संज्ञानयुतं पुत्रन् अजनयत् विभुः अपृथक्धर्मशीलास्ते सर्वे दाक्षायणां नृपः पित्रा प्रोक्ता प्रजा सर्गप्रदेशं प्रयोदशं तत्र नारायण सरस्तीर्थम सिन्धु समुद्रयोः संगमो यत्र सुमहन्नो मुनिसित्ते विषयविदं तत्त्वस्पर्शनादेव विनिर्दोधमलाशयः धर्म पारमहंस्ये च पुरोद्बन्नमदयो अभ्युदयं देवरे तव ये वक्रम पितरादेशेन यन्त्रिताः प्रजा विवृत्तये तन्न देवर्षिस्तान् तदर्शः उवाच चादहर्यस्वः कथं शक्ष्यते वै प्रजाः अतृष्पान्तं भवो यूयं बालिश बद बालकाः तदैकपुरुषं दाश्रमं बिलं चातुष्टनिर्गमं बहुरूपं श्रियं चाभिः पुमांसं पुंसलीपदिं नदीमुपयतो वाहं पञ्चपञ्चात्पुतं गृहं क्वचिदंसं विचित्रकथं शौरभव्यं स्वयं भ्रमिं कथं स्वपितुरादेशम् अभित्वांसो व्यवस्थितः अनुरूपम् अभिज्ञाय अहो सर्गं करिष्यते। श्रीशुवाच तन्निशम्याद् हर्यस्वः औत्पत्तिकमनीषयः वाचगुणं तदेवर्षे स्वयं विभमृषुर्दया वो क्षेत्रं जीवसंख्यं यत्तनादिनिजबन्धनं यत्तनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किम् असत्कर्मभिर्भवेत् एक एवेश्वरस्तुल्यो भगवान् स्वाश्रये परः तम् अतृष्ट्वापवं पुंसः किम् असत्कर्मभिर्भवेत् भवान् नैवेदि यत्कृत्वः बलस्वर्गं गतो यदा प्रत्यग्धामाविद यः किम् असत्कर्मभिर्भवेत् नानारूपा आत्मनो बुद्धिः शैरिणीव गुणान्विता तन्निष्ठम् अगतस्येह किम् असत्कर्मभिर्भवेत् तत्सङ्गप्रंसितैश्वर्यं संसरन्तं कुर्यात् तत्कदिर् अबुधस्येह किम् असत्कर्मभिर्भवेत्
सृष्ट्यप्ययगरीं मायां वेलाकुलान्तवेकितां मत्तस्य तमाभिज्ञस्य किम् असत्कर्मभिर्भवेत् पंचविंशति तत्पाणः पुरुषाद्भुतदर्पणः अत्यात्मनाभूतस्यः किम् असत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्यः बन्धमोक्षाणुदर्शनम् विवेक्तपदमाख्यायः किम् असत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वनिष्कर्षयज्जगत् स्वतन्त्रम् अबुधस्यः किम् असत्कर्मभिर्भवेत् शास्त्रस्य पितरादेशं यो न वेद निवर्तकं कथं तदनुरूपायः गुणविश्रम्योपक्रमेत् यदि व्यवसिता राजन् हर्यस्व एकचेतसः प्रयुस्तं परिक्रम्य पन्थाणम् अनिवर्तनं स्वरब्रह्मणि निर्बाधः ऋषिकेश प्रपदाम्बुजे अहण्डमचित्तमावेशः लोकान् अनुचरन् मुनिः नाशं निशम्यपत्राणम नारदाच्छेलशालिनाम अन्वतप्यतः शोचन् सुप्रजस्त्वं शुचां पदम स वो यः पाजजन्यायाम् अजेन परिसन्तितः पद्रन् अजनयत् दक्षः सबलस्वान् सहर्षशः देवैः भिन्ना समादिष्टः प्रजासर्गे तद्व्रताः नारायणस्वरो जग्मुर्यत्र सिद्धः स्वपूर्वजः ततु स्पर्शनादेव विनिर्दोदमलाशयः जपन्तु ब्रह्म परमं देवस्ते अत्र महत्तवः अपक्षः कदिचिन्मासान् कदिचित् वायुभोजनाः आराधयन् मन्त्रमिमम् अप्यस्यन्त इडस्पतिम् ओं नमो नारायणाय पुरुषाय महात्मने विशुद्ध सत्पदिष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रदेशर्गादीयो मुनिः उपेत्य नारद प्राह वाचकूडानि पूर्ववत् दाक्षायणः संसृतः नागदतो निगमं मम अन्विच्छता अणुपदवीं प्रातॄणां प्रातृवत्सलाः प्रातॄणां प्रायणं प्रातः यो अनुतिष्ठति धर्मवित् न पुण्यबद्ध पुरुषो मरुद्भिः सकलो मोदते एतावदुक्त्वा प्रयुः नारदो अमोघदर्शनः देवे च अन्वगमन् मार्गम् प्रातॄणामेव मारुषः सदृशेनं प्रदेशेनं परस्यानुपदं गताः नाद्याविते निवर्तन्ते पश्चिमः यामिनीरिव एतस्मिन् काल उत्पादान् बहुन् पश्यन् प्रजापतिः पूर्ववन् नारदकृतं पुत्रनाशमुपाशुनोत् चोक्रोधः नारदायासो पुत्रशोकविमूर्छितः देवर्षिमुपलप्याः रोषात् विस्फुरिदातरः दक्षोवाच अहो असाधो साधनम् असाधुलिङ्केन नस्तया असात्महार्यार्भगाणां भिक्षुर्मार्गः प्रदर्शितः ऋणस्त्रिभिरमुक्तानाम् अमीमांसितगर्मणां विद्याधः शेष पावलोहयोरुपयो कृतः एवं त्वं हिरण्यकुलसो बालनं मदिपित् हरेः पार्षदमत्यचरसि यशोः निरपत्रभः अनुबाहवदा नित्यं बोधानुग्रहकातरः हृदे त्वां सहृदक्नमभिः वैरङ्गरम् अपैरीणां नेत्तं पुंसां विरागः स्यात् त्वयः केवलिनां ब्रह्मर्षा मन्यसे यत्युपशमं स्नेहपाशनिकृन्दनं नानुभूय न चाणादिः पुमान् विषयदीक्ष्णतां निर्विद्येत स्वयं तस्मन्न तदाह भिन्नतिः परः यन्नस्तम कर्मसन्तानं साधनं गृहमेदिनां कथवाणसि दुर्मर्शं विपर्यं तपमर्षितं तन्दुषन्तन यन्नस्तम अपत्रमचर पुनः अस्मलोकेशते मूढः न भवेत् भ्रमतपदम् शेषुवाच प्रतिचक्राः तद्बाणं नारदः साधुसम्मतः एतावन्न साधुवादो हि तितिक्षेते स्वयं श्रीहरे नमः शर्म शरण नमः गोविगार्जुनस्मरणं गोविन्द अधषष्ठाध्यायः श्रीशुवाच तलप्राचेतसो असिज्ञाम् अनुनीदः स्वयं भवः षष्ठीं सञ्जनयामासः दुहित्रः पितृवत्सलः दशतर्माय कायन्तोर्विषट् त्रिणव दत्तवान् बोधाङ्गिर कृशास्वेभ्यो ते दाक्ष्याय चापरः नामधेयान् यमोषां त्वं सावत्यानां च मे शृणु यासं प्रसूति प्रसवेर्लोकः आपरितास्त्रयः बाणलप्ता खगुब्जामीर् विश्वः सात्यमरुत्वदि वसुर्मुहूर्तः सङ्कल्पः धर्मपत्न्यः सुतन शृणु बाणस्तदेव ऋषभः इन्द्रसेनस्तदोत्रभः विद्युतः लम्बायस्तदश्च स्तनयुत्नवः खगवः सङ्गडस्तस्यः कीकडस्थलयो यतः पवोदुक्राणि चामेयः स्वर्गनन्दिस्तदो अपवत् विस्फते वास्तुविश्वाय अप्रजंस्तान् प्रचक्षते सात्यगणस्तु सात्याय अर्थसिद्धिस्तु तत्सतः मरुत्वंश जयन्तश्च मरुत्वत्यं बभूवधुः जयन्तो वासुदेवं स उपेन्द्र इति यं विदुः मुहूर्तिका
देवगणा मुहूर्तायाश्च जक्तिरिः ये वै बलं प्रयच्छन्ति बोधानम स्वस्व कालजम् संकल्पयाश्च संकल्प कामः संकल्प च स्पृहः असो अष्ट वसो पुत्रस्तेषां नामानि मे शृणुः लोणः प्राणः ध्रुव अर्को अग्निदोषो वसुर्विभा वसुः द्रोण्यश्चापि मदेः पत्न्यः हर्षशोकभयादयः प्राणंश्च ऊर्जस्पति भार्यासह आयुः पुरोजवः द्रवस्य भार्यान्तरणिरसूद विविध पुरः अर्कस्य वासना भार्यापुत्रस्तर्शतय दर्शातय स्मृतः अग्निर्भार्या वसोर्धारा पुत्र द्रविणघातयः स्कन्दश्च कृत्तिका पुत्रः ये यशाघातयस्ततः दोषस्य सर्वरी पुत्रः शिशुमारो हरे कलः वासोराङ्गिरसी पुत्रः विश्वकर्मा कृते पतिः अधः तदो मनुश्चाक्षुषो अभूत विश्वे सात्य मनोसुतः विवाह असुदोषा विष्टम रोचिषम आदपम पंचयामादबोधन हीयनः चक्रति कर्म सरोभासूद भूतस्य भार्या रुद्रं च कोडिशः दैवदाजः भवो भीमो वामः उक्रो वृषाकभिः अजयपादहिर्बुन्त्यो बहुरूप महानिधि रुद्रस्य पार्श्वदाचार्यः घोरः बोध विनायकः प्रजापतिराङ्गिरसः स्वतः पत्नी पितृर्नद आदरवाङ्गिरसं वेदं पुत्रत्व चाहुरत्व सदिः रसास्वाचाक्षुषी भार्यायाम धूम्रकेशम् अचिचनत् दशनायाम वेदसरो देवलं पयनं मणुम दक्षस्य वरदा तत्रः पतङ्की यामिनीति च पतङ्क्यसोदपदगान् यामिनी शलभानत सुवर्णसोदगरुडं साक्षात् यज्ञसवाहनं सूर्यसोदमणुरं च कर्तुनाहनानेकशः कृत्तिकादीनि नक्षत्राद्यन्तो पत्न्यस्तु वरदः दक्षसावतु स अणपत्यस्तासु यक्ष्मग्रहातितः पुनःप्रसाद्यतं सोमः कलां लेवे क्षयेतिताः शृणुनामानिलोहणम मातृणम शङ्कराणि च अध कश्यपपत्नी नम यत्प्रसूदं मिदं जगत् अदितिथि तनो काष्ठहारिष्टः सरसा इलः मुनिक्रोधवसः ताम्र सरभिः सरसा तिमिः तिमिर्यादो गणः आसन्न स्वापतः सरमासुदाः सुरभिर्महिषगावो ये चान्द्यः पिशभान्धवः ताम्रायः श्रेणकृत्रात्या मुनिषप्सरसां गणः तान्द्रशोकादज्ञ सर्पराजं क्रोधवशात्मजः इलाय बूरुः सर्वे यादतानश्च सौरसाः अरिष्टायाश्च गन्धर्वः काष्ठायाः ते शबेदराः सुधा धनुर् एकषष्टिस्तेषां प्राधानिकान् शृणु ते मत्तः सम्बरो अरिष्टः हयग्रीवः विभावसः अयोमुखः सङ्गशिरः स्पर्बाणः कपिलो अरुणः पुलामा वृषपर्वचः एकचक्रो अणुधावनः मृगेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयः सर्वाणः सुप्रभं कन्यामुवाह दां नमुचिकिल वृषपर्वणस्तु सर्मिष्टं ययादिर्नाहशो बलि वैश्वानरसुधा यश्च सदस्यश्चारुदर्शनः उपदानवे हयशिरा अपुलामः कालः तथा उपदानवे हिरण्यक्षः कृद हर्यशिरामन्द्रवः पुलामं कालकं चित्ते वैश्वानरसुते तुकः कवियेम अधः भगवान् कश्यप ब्रह्मचोदितः पौलमः कालके यश्च दानवः युद्धशालिनः अयोषष्टिसहस्राणि यज्ञांस्ते विदुप्पिदा जगान स्वर्गदहो राजन्येकः इन्द्र प्रियंगरः विप्रचित्तिः सिंहिकायाम शतम चैहिम् अचिचनत् राहुश्चेष्टं केदशतं ग्रहत्वं च ग्रहत्वं य उपागतः अतदर्शयतं वंशो यो अदितेरनुपूर्वशः यत्र नारायणदेवः स्वांसेन अवतरत् विभुः देवस्वान् अद्यमा पुरुषः त्वष्टाद स्वाविदादवर्णः मित्रः शत्रुक्रमः व्यवस्पदः सात्तदेव संज्ञासु यद वै मणुं वेदनं च महाबाह यमं देवं यमीमिं तदा सैव भूत्पादः बडवा आसत्यो सुषवे भुवि छाया शनैश्चरं लेभे सावर्णिमच्च मणुं ततः कन्यां च तपदिम या वै वव्रेः संवरणं पदिम् अर्यं नः मातृका पत्निः दयश्चर्षणयः सुधाः यत्र विमानुषि जाति ब्राह्मणा चोपकल्पिता भूषणापत्य पिष्टादुः भक्तदन्ता भवत् पुरः यो असव दक्षाय कुविदम जहास निवृत्तत्यजः तष्टैत्यानुजः बाध्यः रचना नाम कन्यका सन्निवेशस तयोर्जक्ते स्वरूपश्च वीर्यवान् तम्बप्रते सरगणः स्वश्रियं त्रिशतामपि विमदेन परित्यक्ता गुरुणः आङ्गिरसेन यत् श्रीहरे नमः शर्म नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द
अदशब्दमत्ययः राजोवाच कस्य हेतुः परित्यक्त आचार्येण आत्मनः स्वरः एतदाचक्ष्व भगवान् शिष्याणाम् अक्रमं गुरोः। शिशुवाच इन्द्रस्त्रिभुवनैश्वर्य मदोल्लङ्घित सत्पथः मरुभे वसुभिः रुद्रैरादित्यै रुपुभिर्नृप यस्य देवस्य सत्यश्च नासत्याप्यां परिषदः सत्यचारण गन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधरम् अप्सरोभिश्च किन्नरैः पदगोरकैः निषेव्यमाणो भगवानस्तो यमानश्च भारतः बुभगीयमाणो ललितम् आस्थाना अध्यासनाश्रितः पाण्डुरेण अधपत्रेण चन्द्रमण्डलचारण युक्तश्चान्यः पारमेश्चैश्च अमरव्यजनादिभिः विराजमान पौलम्यः सहात्तासनया वृषम् स यदः परमाचार्यं देवानाम् आत्मनश्चैः नाप्यनन्दत सम्प्राप्तं प्रत्युत्थानासनादिभिः वाचस्पतिं मुनिपरमसुरासुरं नमस्कृतं नो चच्चार आसनादिन्द्र पश्यन्नपि सभागतम् ततः निर्गत्य सहसा कविराङ्गिरस प्रभुः आय्य स्वगृहं दर्शनं दत्त्वा श्रीमद्विक्रियां तर्ह्यवः प्रतिपुत्येन्द्रो उरुहेरणम् आत्मनः अर्हयामास सदसे स्वयमात्मानमात्मनः अहो पद मम साधु कथं वहि तप्रबुद्धिना यन्मयैश्वर्यमतेन कुरुः सदसि तात्कृतः कृत्य पंडितः लक्ष्मीं त्रिविष्टव पदे रवि ययाहम् आसुरं भावं नीतो अद्यः विबुधेश्वरः य पारमेष्टम दर्शनम् अधिदृष्टन् न कश्चनः प्रत्युत्तिष्ठेत् इति ब्रूयदर्पं तेन परं विदुः देशं कुपतौ देष्टो नाम पदताम तमसि ख्यतः ये सतत्योर्वशस्ते वै मच्यन्त्य अस्मप्लवा इव अदाहम् अमराचार्यम् अहाददर्शनं तुजम् असादयश्येनशः शेषः तच्चरणं स्पृशन् एवं चिन्तयतस्तस्यः महोनः भगवान् गृहात् बृहस्पतिर्गतो अतष्टम् कदिमत्यात्ममायया गुरर्नादिगतः संख्यां परीक्षण भगवान् स्वराट् ध्यायन्ति यः स्वरयुक्तः सर्वः नालभदात्मनः तच्चैवासुरः सर्वे आश्रित्यावसनसम्मतं देवान् प्रत्युत्तमं चक्रुर्दुर्मद आदतायिनः तैर्विशिष्टेषु दीक्ष्णैर्निर्बन्नाङ्गोरो बाहवः ब्रह्माणं शरणं जग्मुः सकेन्द्रः नतकन्तरः तांस्तदाप्यर्थितान् वीक्ष भगवान् आत्मबोधजः कृपयः पर्यादेव उवाच परिसान्त्वयन् ब्रह्मोवाच अहो बदस्वरश्रेष्ठः ह्यपत्रं बः कृतं महत् ब्रह्मेष्टं ब्राह्मणं वृदान्तम् ऐश्वर्यान् नाप्यनन्तत दस्यायमनयस्यासीत् अरेप्यवः परापवः प्रक्षिणेभ्यः स्ववैरिप्यं समृत्तानं च यत् सुराः अभवन्तशतः पश्यः प्रक्षिणान् गुर्वधिक्रमात् सम्प्रत्युपचितान् भूयः काव्यमारात्य भक्तितः आदिदीरण्य नरेण मम बहिप्रकृते पदः त्रिविष्टवं किं गणयन्त्यपेत्यमान्त्र प्रभूणाम् अनुशिक्षितार्थः न विप्रभोविन्द रवीश्वराणम भवन्त्यपत्राणि नरेश्वराणम तत्स्वरूपं भजदासि विप्रं तपस्विनं त्वाष्ट्रम् अदात्मवन्तं सभाजुतात्तन स विदास्यते भोः यदि शमिष्यत्वम् उदाय उदास्य कर्म शिशुवच स दे एवं उदिता राजन् ब्रह्मणः विगतस्वरः ऋषिम त्वाष्ट्रमुपप्रजः परिष्वज्येतुमब्रुवन् देवोचः वयं ते अदितयः प्राप्तः आश्रयं वक्त्रमस्तु ते कामसम्पद्यतां ततः पितॄणां समयोचितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सदाम अभिपुत्र वदां ब्रह्मण किमुदः ब्रह्मचारिणम् आचार्य ब्रह्मणो मूर्तिः पितः मूर्ति प्रजापतिः प्रातः मरुत्पतिर्मूर्तिर्माता साक्षात् श्रीदेस्तनुः अयः भगिनी मूर्तिः धर्मस्य आत्मादितिः स्वयं अग्निरप्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणाम् आर्तानाम् आर्तिं परपराभवं तपसा वणिगंस्ताद् सन्देशं कर्तुमर्हसि वृणीमहे तु वाक्यायं ब्रह्मिष्टं ब्राह्मणं कुर्म यदाञ्जसा विजयश्यामः सपत्नंस्तव तेजसा न गर्हयन्ति ह्यर्थेषु ह्यभिष्टाङ्घ्री अभिवादनं छन्दोप्यो अन्यत्र न ब्रह्मण वयो ज्येष्ठस्य कारणं ऋषिर्वाच अप्यतीत स्वर्गणः पौरोहित्ये महादवः न विश्वरूपस्थानः प्रसन्नश्रक्ष्णया गिरा विश्ववाच विकर्षितं धर्मशीलैर्ब्रह्मवच्च उपव्ययं कथं न मत्पितुः नादः लोकेशर् अभियाचितं प्रत्याख्यास्यति यच्च तच्छिष्यः स एव स्वार्थ उच्यते अहिंसराणां ते
प्रत्याख्यास्यसि तशिषः स एव स्वर्त उच्यते अकिंचरणं हि तनं सुलोचनं देनः निर्वर्तिते साधु संसत्प्रियः कथं विकर्क्यं नो करोमि अधीश्वराः पौरोदशम हृष्यधियेन दुर्मतिः तदा भिन्न प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतं प्रार्थितं सर्वं प्राणिरर्थश्च साधये श्रीशुवाच देव्य जैवं प्रतिश्रुत्य विश्वरूप महातपः पौरोहित्यं मृतश्चक्रे परमेण समाधिना स्वरत्पिशाम श्रियम् उक्तम् औसनस्यापि विद्यया आचित्यदान् महेन्द्रायः वैष्णव्यः विद्यया विभुः यया गुप्तः सह साक्षो दीक्ष्ये असुरचमुर्विभुः तां प्रहस महेन्द्राय विश्वरूप उदारदिः श्रीहरेण शरणं गोपिकार्जुन स्मरणगोविन्द अदाष्टमोऽध्यायः राजोवाच यया गुप्तः सह साक्षः सभाहान रिपुसैनिकान् क्रीडन् विडचित्तः त्रिलोक्यपुभुजे अश्रियम् भवंस्तन्न ममाख्या हि वर्मः नारायणात्मकं यदा आददायिनः शत्रुनिगेनः गुप्त अजयन्मृते शिशुवाच विदः पुरोहितस्त्वाष्ट्रो महेन्द्राय अनुपृच्छ्यते नारायणाख्य वर्मः तदिहैकमानः शृणु तस्रुवाच तौदङ्घ्रिवाणि आशम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरण्यासो मन्त्राप्यं वाक्यतस्य नारायणमयं वर्मः सन्नह्यत् भय आगदे पादयोर्जानुनोरुर्वोर्वोर् जानुनोरुर्वोर् उदरे जानुनोरुर्वोर् सत्यदोरसि पादयोर् जानुन ऊरुर्वोर् उदरे सत्यदोरसि मुखे सरस्य अणुपूर्व्यात् ओंकारादीनि विन्यसत् ओं नमो नारायणायेति विवर्जयम् अदाभिभा करण्यासं तदा कुर्यात् द्वादशाक्षर विद्यया प्रणवादि यहारन्तं अंगुल्याङ्गुष्ठपर्वसु न्यसेत् हृदय ओंकारम विहारम अणुमूर्तनि षकारन्तः ब्रवर्मध्ये नकारम शिखया यदिशेत् वेकारम नेत्रयोर्युज्यन् नकारम सर्वसन्देशो महारम अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधः स विसर्गं पठन्तं तत् सर्वदिक्षु विनिर्दिशेत् ओं विष्णवे नमः इति आत्मानं परमं ध्यायत्ययं षट्शक्तिभिर्युतं विद्यातेजस्तवो मूर्तिर्मिमं मन्त्रम् उदाहरेत् ओं हरिर्विदित्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः अधिकेन्द्रपृष्ठे तराजि चर्मासि कदेषु चावः पाषाण तथानुहाष्टगुण अष्टबाहुः जलेषु मां रक्षतु मत्यं मत्स्यमूर्तिः यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु माया वडुवामनाव्यात् त्रिविक्रमके अवधु विश्वरूपः दुष्केष्वडव्याजि मुखादिषु प्रभुः पायान् ऋषिम्मम् असुर्योधवारिः विमञ्चदौ यस्य महाट्टहासं दिशः विनेतन्यपदंश्च गर्भः रक्षत्वसोमात्मनि यज्ञकल्पः स्वदंशयोन्नीततरो हराहग रामात्रिगौडेश्वर विप्रवासे सलक्ष्मणाभ्यात् वरदकृजास्मान् मम कृतः अखिलत् प्रमादा नारायण पादुस्तरश्च हासत् ततस्तयोः दद योगनाथः पायात् कुणेशः कपिलः कर्मबन्धात् सनत्कुमार अवध कामदेवात् शेषा इमां पदे देवहरणात् देवर्षिवजः पुरुषार्चनान्तरात् कूर्मो हरिर्मम निर्यात् अशेषात् धन्वन्तरि भगवान् पार्थपत्यात् तद्वद् भयादृशवो निर्जितात्मा यज्ञस्य लोहात् अवदात् जनान्तात् बलोगणात् क्रोधवशात् अहीन्द्रः तयिवायुनः भगवान् अप्रबोधात् उत्तस्तु भाखण्डगणात् प्रमादात् कल्गिः कलेः कालमलात् प्रभातो धर्मवनायोर्कृतावतारः मां केशव कथय प्रातरभ्यात् गोविन्द आसङ्गमात्तवेनुः नारायण प्राह्ण उदात्तशक्तिः मध्यन्तने विष्णुररीन्द्रपाणिः देवावरक्ष्ण मधुः कृतन्वा सायन्त्रिराम वधु माधवो मां दोषे ऋषिकेश उदात्तरात्रे निषीदयैव वधुः पद्मनाभः श्रीवत्सदामां दामापररात्रीशः प्रत्युषयीशः आशिधरो जनार्दनः दामोदराव्यात्तानुसन्त्यं प्रभादेः विश्वेश्वर भगवान् कालमूर्तिः चक्रं जुहान्तानल दिक्मनेमि भ्रमत् सामन्तात् भगवत्प्रयुक्तं
तन्दक्ति हरिसैन्यमाशु अक्षम यदा वादसको हुदाशः पदे असने स्पर्शन निष्पुलिंगे निष्पिंडे अजित प्रियासी कुष्मांड वैनायक यक्षरक्षो बोधक्रहं चोर्नयारेण्य त्वं याददान प्रमद प्रेतमातृ पिशाच विप्रग्रह घोर दृष्टिन नरेंद्र वित्रावय कृष्ण बोरिदो भीमस्वन हरे हृदयानि कंपयन् त्वं दिक्मधारासि वरारि सैन्यम ईश प्रयुक्तो मम चिन्ति चक्षुंषि चर्मच्छद चंद्र चादयं त्वषा महोनां हरपाव चक्षुषाम यन्न वयम गृहेभ्य अभूत् केदुप्यनृप्येव च सर्वेष्वेभ्य दंशेभ्यः भूतेभ्यो एव वा सर्वान् एतानि बहवन् नामरूपास्त्रकीर्तनात् प्रयान्त संशयं सत्य येन हर्षय प्रदीपकः वरुड भगवान् स्तोत्रस्तवश्चन्तो मय प्रभुः नक्षत्रशेषकृच्छेभ्यः विश्वक्सेनः स्वनामभिः सर्व आबुद्भ्यो हरे नाम रूपायनायुधानि नः पुत्रेन्द्रिय मन प्राण पांथो पार्षदभूषणाः यदा हे भगवान् देवः वस्तुतः सतश्च यत् सत्यनानेन नः सर्वे यान्त नाशमुपद्रवः यदैकात्म्यानुभावानां विकल्परहित स्वयं भूषणायुत लिङ्गाख्या दत्त शक्ति स्वयमायया तेनैव सत्यमानने सर्वज्ञः भगवान् हरिः पादसर्वैः स्वरूपिणः सदा सर्वत्र सर्वगः विदक्षुः दक्षत्वमद समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रजाभयं लोकभयं स्वनेनः स्वतेजसा त्वस्त समस्ततेजः भगवन्निदमाख्यादं वर्मः नारायणात्मकं विजयस्य अंजसा येनः दंशितो असुरयोधवान् एतद्धारयमाणस्तः यं यं पश्यति चक्षुषः पदावः संस्पृशेत सत्यः सात्वसात् स विमुच्यते न क्वचित् भयं तस्य विद्यं धारयतो भवेत् राजदस्योग्रे आदिप्यो व्याघ्रादिप्यश्च कर्षचित् यमां विद्यां फला कश्चित् हौशिको धारयन् त्वचः योगधारणया स्वाङ्गं जहोस वर्धन्वनि तस्योपरि विमानिनः गन्धर्व परिरेखता ययौ छत्रतः स्त्रीभिर्वृधो यत्र त्वचक्षयः अवणन्यपदत् सत्यः सभिमानः ह्यवाक्षिराः स वालकिल्यवचनात् अस्तिन् यादाय विस्मतः प्रास्य प्राची सरस्वत्यं स्नात्वा धामस्पमन्भगात् शिशुवच यैदम शृणुयात् काले यो धारयति छात्रतः तं नमस्यन्ति बोधाने मुच्यते सर्वतो भयात् येदां विद्याम् अधिगतः विश्वरूपाच्छतक्रतुः त्रैलोक्य लक्ष्मीं बुभुजे विनिर्जित्य मृदे असुरान् श्रीहरि नमः शर्म गोपिकाश्वरस्मरण गोविंद गोविंद अथ नवमोऽध्यायः पोतिमणि श्रीमद्भागवते महापुराणे संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नाम अष्टमोऽध्यायः श्रीहरि नमः शर्म गोपिकाश्वरस्मरण गोविंद गोविंद अथ नवमोऽध्यायः श्रीशुकोच तस्यासन् विश्वरूपस्य शिरांसि श्रीशुकोवाच तस्यासन् विश्वरूपस्य शिरांसि त्रीणि भारत सोमवेदं सुरावेदम् अन्नादिमिति सुषुम सवै बर्हिषितो देवेभ्यो बाहुं प्रत्यक्षमुच्चकैः आवदत्त यस्य पितरः देवः सप्रश्रयं नृप सेयव हि ततो बाहुं परोक्षम् असुरान् प्रति यजमानो वहत् बाहुं मातृस्नेहवशानुगः तत् देवहिरणं तस्यः धर्मालीकं सुरेश्वरः आरक्ष्य दर्शभं वेदस्य तच्छिष्यान्यच्चिनत् ऋषा सोमवेदं तु यत् तस्य शिरासित् कपिञ्चलः कलविङ्कः सुरभेदम् अन्नादम् यत् स दित्तिरिः ब्रह्महत्यम् अञ्जलिना जक्रहत् यत् अवीश्वरः संवत्सरान्ते तदकं बोधानं स विशुद्धये भूमि अम्बुत्रम योषिप्यश्चतुर्था व्यभजत् हरिः भूमिस्तरीयं जक्रः गाधपूर्वरेण बहिः ईरिणं ब्रह्महत्यायाः रूपं पोम प्रदृश्यते दुर्गं छेदविरोहेण वरेण चक्रहोत्रमः देशं निर्यासरूपेण ब्रह्महत्या प्रदृश्यते सस्वत्कामवरो वरेणाहं स्तुरीयं चक्रुस्त्रिः रजोरूपेण दास्पम्भो मासि मासि प्रदृश्यते रव्यभूयो वरेणावस्तुरीयं चक्रुर्मलमतासु बुद्बुदपेणाप्यं दृष्टं तत्हारदे दक्षिपण्य आदपत्त सदस्त्वष्टा जुहावेन्द्राय शत्रवे इन्द्रशत्रवे तस्त्वमाचरं जहि वित्वशम अदान् बाहार्य वचनात् उत्थितो
घोरदर्शनः कृतान्त इव लोहनमयुहान्त समये यदा विश्वक्वपत्तमाणं तमेषु मात्रं दिने दिने तप्तशैलप्रदेकाशं सन्त्याप्राणिकवर्चसं तप्ततां रसिकास्पर्शं मत्याह्नार्कोक्रोचनं यदीप्यमाने त्रिशिखे सोलः आरोप्य रोदसी प्रत्यन्तम् उन्नदन्तं च चालयन्तं पदामहिं तरी गंभीर वक्रणः पिबता च नभस्थलम देहदः जिह्वयक्षाणि प्रसिद्धः भवनत्रयम महदः रौद्रदंशनः चुम्बनाख्य मुहुर्मुहुः तित्रस्तः तत्र वुर्लोह वीक्ष्य सर्वे दिशो दशः येनावृतः यमे लोहस्तमसा त्वाष्टमूर्तिनां सव्यवृत्रः इति प्रोक्तः पावः परमदारुणः तं निजक्नुर् आविधृत्य सगणः विबुधर्षभः स्वै स्वै दिव्यास्त्रशस्त्रैः स्वाकृसत् दानि कृष्णसः अदस्ते विस्पदः सर्वे विषण्णः कृस्ततेजसः प्रत्यञ्चमादिपुरुषम् उपदस्तुः समाहिताः देववचो वायुवम्बराग्नि अपुषितयस्त्रीलोक ब्रह्मादयः वयमुत्पजन्तः हराम यस्मै परिमन्तको असौ विवेदे यस्मात् अरणं तदो नः अविस्मितं तम परिपूर्णकामं स्वेनैव लाभेन समम प्रदर्शपशान्तं विनोवसद्भत्यपरं हि बालिशः स्वाङ्ग्लेन अदितिदत्ति सिन्धुं यशोरशृङ्गे जगदिं स्वानावं मनुर्यदा आवत्य तदारमुदुर्गम स एव नस्त्वाष्ट्रभयात् दुरन्तात् त्रादः आशिदान् वारिचरो अभिनूनम पुरा स्वयंभुरभि संयमाम्बस्योदीर्न वादुर्मिरवैः कराले योगारविन्तात् पद्यस्तदार तस्मद्वयात् येन स दोनो अस्तु पारः ययेगैषो निजमाय्यानः ससज्ज येनानुसृजाम विश्वमं वयं न यस्यामि परसमीहतः पश्याम लिङ्गं पृथगीशमानिनः यो न सपत्नेन पुरुषं मत्यमाणाद्न देवर्षि दिव्याङ्गुषु नित्ययेवः कदावदारस्तनुभिः स्वमायः कृत्वः आत्मसात् वादि युगे युगे च तमेव देवं वयम् आत्मदैवतं परं प्रधानं पुरुषं विश्वमन्यं वचाम सर्वे शरणं शरण्यमा स्वाणं सनो दास्यदिन् महात्मा शिशुवाच इति तेषां महाराजः शरणम् उपतिष्ठतां प्रदेश्यामदेश्य भूतावपि सङ्गचक्रगदातरः आत्मतुल्यः षोडशभिर्विनाः श्रीवत्सकौस्तुभौ पर्युपासितम् उन्नित्र शरदम्बुरो हेक्षणं तस्मात् तमावणौ सर्वे देक्षणाह्लाद विकृविह्वलाः दण्डवत् परितः राजनचनिरुत्थाय दुष्टुभुः देववचो नमस्ते यज्ञविद्याय वयसे उदयदे नमः नमस्ते शस्त्रचक्राय नमः सुबुरुहूतये यद्य गदीनां दुष्टानां विशुद्धो परमं पदम् नार्वाचिनः विसर्गस्य दादर्वेदितुम् अर्हति ओं नमस्ते अस्तु भगवान् नारायण वासुदेव आदिपुरुष महापुरुष महानुभाव परम मंगल परम कल्याण परम कारुणिक केवल जगदाधार लौकिकनाथ सर्वेश्वर लक्ष्मीनाथ परमहंस परिव्राजकैः परमण आत्मयोग समाधिनः परिभावित परिस्फुट पारमहंस्य धर्मेत् गाढिततमः कपाटत्वारे चित्ते अभाप्रदः आत्मलोके स्वयं उपलब्ध निजसुखानुभवो भवान् द्रवबोधयवः दवायमविहारयोगो यदर्शनो अशरीरः यदमाने अनवेक्षितस्मत् समवाय आत्मनेवाभिक्रियम् आनेन सगुणम् अगुणः सृजसि पासि हरसि अदत्त भवान् किं देवदत्तपदिः गुणविसर्गपरितः पारतन्त्र्येण स्वकृत कुशलम फलम् उपादतात् आहोस्वित् आत्मराम उपशमशीलः समंजस दर्शन उदस्ते भाव न विदामः न हि विरोध उभयम भगवत्य अपरिगणितं गुणगणे ईश्वरः अणवगाख्यं माहात्म्ये अर्वाचीन विकल्प वितर्क विचार प्रमाण भास कुदर्क शास्त्रगलिल अंतकरणाश्रय दुर्वक्तः वादिनम विवादान अवसरम उपरद समस्त मायामये केवलः एवात्म माया अंधत्ताय कौन वर्तः दुर्करहिवः भवति स्वरूपतया भावात् समविषम मदीनम मदमानुवसरसि यथा
रज्जुखंड सर्वादि विधियामय स एव हि पुनः सर्ववस्तुनि वस्तुस्वरः सर्वेश्वरः सकल जगत् कारणबोधः सर्व प्रत्यात्मत्वात् सर्वगुण वासः उपलक्षितः एक एव पर्यवशेषितः अधः वावतवः महिमामृत रस समुद्र विपुरुष सगत अवलिडया स्वमनसि नित्यन्तमान अनवरत सुखेन स्मरित दृष्टस्वत विषय सुखले सहवासः परम भागवत एकांतः भगवती सर्वभूत प्रिय सुकृति सर्वात्मनि द्वितरं निरन्तरं निर्वृत मनस कथमोहपा ये मधु मदन पुनः स्वार्थवसलः ख्यात्म प्रिय सुहृदः साधुवस्तचरणाम्बुजा शरणाम्बुजानुसेवां पशुजन्तेन यत्र पुनरियं संसार बद्यावर्तः त्रिभुवन आत्मभवनं त्रिविक्रमः त्रिनयनः त्रिलोकमनोहरानुभाव तदेव विभूतयो तिदिजदनुचादयश्चापि देशम् अणुपक्रम समयो अयमिति स्वात्ममायया सुरनरमृकं मिश्रितं जलचराकृदिभिः यदापराधं दण्डं दण्डतर तदत्त एवमेणम् अभि भगवञ्जहि त्वाष्टमुद यदि मन्यसे अस्माकं तावकाणं तपः नतानं ततः तथा महदपः चरणनलिन युगलध्यानानुपत्त हृदय निकटानां स्वलिङ्गं विवरेण आत्मसात्कृतानाम् अनुकम्बानुरञ्चित विशदरुचिर शिशिरस्मिद अवलोकेन विकलितमधुरं मुखरसामृतकलयां छान्दस्तापम् अणकर्कसि समेदम् अध भगवस्तवास्माभिः अखिल जगत्तुत्पत्तिस्थितिलय निमित्तायमान दिव्यमाया विनोदस्य सकल जीव निकायानाम् अन्तर्हृदयेषु बहिरपि च ब्रह्मप्रत्यगात्मस्वरूपेण प्रधानरूपेण च यथा देशकाल देहावस्थान विशेषम तत्त्वपदानोपलम्बक दयानुभवतः सर्वप्रत्यय साक्षिणः आकाश शरीरस्य साक्षात् परब्रह्मणः परमात्मनः कियानिकवः अत्यविशेष विज्ञापनीय स्यात् विस्फुलिङ्गादिभिरिव हिरण्यरेतसः अतएव स्वयं तत्त्वबलकल्पनया अस्माकं भगवतः परमगुरोस्तव चरणसदं पलासच्चायां विविध वृजन संसार परिश्रमोपशमनीम् उपसुदानं वयं यत्कामेनो उपसादिताः अदो ये च हेत्वाष्टमग्रसन्तं भवनत्रयं अंक्रस्तानि येन नः श्रीकृष्णे तेजां शास्त्रायुधानि च हंसय दहरनिलयाय निरीक्षकाय कृष्णाय मृष्टयशसे निरुपक्रमाय सत्संग्रहाय ववबान्तनिज आश्रमाप्ता वन्दे परिष्टगतिये हरये नमस्ते शिशुवच अदिवमीडितो राजने सादरं त्रिदशैर्हरिः समुपस्थानमाहन्यं प्राहदान् अभिदन्तितः शिवहणवाच प्रीतो अहं वः सुरश्रेष्ठः मधुबस्थानविद्यया आत्मैश्वर्य स्मृति पुंसां भक्तिश्चैव यया भविमयि किं दुरापमयि प्रीते तदापि उपदर्शपः मयि एकान्तमदि नान्यन्मत्तो वाञ्छति तत्त्ववित् नवेदः कृपणस्य आत्मनः गुणवस्तुदृक् तस्य तान्निच्छतो यच्चत् यदि सो अभि तदापितः स्वयं निश्चयसंविद्वान् भक्त्यज्ञाय कर्म हि नरादिरोहिणः अपत्यं वाञ्छतो हि विषक्तमः भगवन्नियातपत्रं बहु तत्यञ्चं ऋषिसत्तम विद्याव्रतधरदवः सारम गात्रं याचत माचरम सवा आदिगतः तत्यङ्ग अस्मिप्यं ब्रह्मनिष्कलं यत् अस्मशिरो नामः तयोरमरदाम् अभ्यदत् तत्यङ्ग अदर्पणस्तष्ट्रे परमवेद्यं मतात्मकं यस्वरूपा यत् प्रादत् त्वष्टा यत् त्वं मतास्ततः यस्मप्यं याचितो अस्मिप्यं धर्मज्ञः अङ्गानि दास्यति तदैस्तरायुधश्च श्रेष्ठः यस्वकर्म विनिर्मितः येन वृत्रशिरो हर्तः मत्तेजः उपब्रह्मितः तस्मै विनिहते यूयं तेजः अस्त्रायुधसंवदः वय प्राप्स्यत वत्रम्भोः न हिंसन्ति च मत्परान् श्रीहरे नमः शरणमः गोविगार्जुनस्मरण गोविन्द गोविन्द अदशमध्यायः श्रीशुवाच इन्द्रमेवं समादिश्च भगवान् विश्वपावनः पश्यताम् अनिमेषाणं तत्रैव तदे हरिः कदापि याचितः देवे ऋषिरादर्पणो महान् मोदमः उवाचेत प्रहसन्निपभारत अभिवृन्तारकः यूयं न जानीत शरीरे नमः संस्थायम यस्पवित्रोः
दुत्सहश्चेतनापः यजे विष्णुनां चे बाणमात्मः त्वष्ट इहेप्सितः क वत्सहे दत्तां तादं भिक्षमाणाय विष्णवे देवोछो किं न तत्तदस्तेजं ब्रह्मण्य पुंसां भूतानुकम्पितां प्रपद्यतानां महतः पुण्यश्लोकेत्य कर्मणां ननो स्वार्थपरो लोहो न वेदः परसङ्कटं यदि वेदन्न प्राचेतः नेदि न यदीश्वरः पृष्ठवच धर्मं स्वदुकामेन यूयं मे प्रत्युदाहृतः येष वः प्रियमात्मानं त्यजन्तं सन्त्यजाम्यहम् यो अत्रवाणात्मना आदा न धर्मं न यशपमान एकेदबोधतयः स ईशोच्चः स्थावरैरपि यदावनव्ययः धर्मः पुण्यश्लोके उपासितः यो बोधसोः हर्षाप्यमात्मः शोचति हृष्यति अहो दैन्यम् अहो कष्टं पारक्यः क्षणभङ्गुरैः यन्नोपकुर्यात् स्वार्थे मध्यः स्वज्ञादिविग्रहैः शिशुवच एवं कृतं व्यवसितो तज्जङ्गातर्पणस्तनुं परे भगवति ब्रह्मण्यात्मानं यन्नयञ्चहो सन्नयञ्चहो यादक्षासु मनोबुद्धि तत्र तस्तमवन्तरः आस्थितः परमं व्योहं न देहं बुभुदेव गतम् आद्यन्तो वज्रमुत्यम्य निर्मितं विश्वकर्मणः मुनिः शक्तिभिः उत्सुक्तः भगवत्यजसान्वितः तत्तदेव गणैः सर्वैर्गजन्त्रोपर्यशोपते स्तूयमानः मुनिगणेन त्रैलोक्यं हर्षयन्निव वृत्रमप्यत्रवच्चेत्तुम् असुराणीकयूतभिः पर्यस्तमोजसा राजन कृतः रुद्रयवान्तकं तदसुराणामसुरैः रण परमदारुणः त्रयधामके नर्मदायाम् अभवन् प्रथमे युगे तत्र वसुभिरादित्यैः अस्मिन् प्रियाम पितृवत्पक्ष्णिभिः मरुद्भिः सत्यैर्विश्वे देवैर मरुत्पदिं दृष्ट्वा वज्रधरं शक्रं रोचमाणं स्वया श्रिया नामृष्यत् नासुरः राजन् मृदे वृत्रपुरस्सरः नमुचः सम्भरः अनर्वा ते मुत्ता ऋषभ अम्बरः हयग्रीव शङ्कुशिरः विप्रचित्य रामोऽयो मुखः पुलमवृषभर्वचः प्रहेदिर् उत्कलः ऐतय्य दानव यक्षः रक्षांश्च महर्षभः सुमालिमालि प्रमुखः पार्थस्वर परिच्छदः प्रतिशित्येन्द्रसेनाक्रं मृत्योरवि दुरासदम् अप्यर्थयन् असम्भ्रान्तः सिंहनादेन दुर्मदः कथाभिः परिहे बाणिः प्रासम् उद्गलदोमरिः सोर्हे परस्वतिः कर्कैः सदग्निभिर्कुशुण्डिभिः सर्वदा अवागिरन् अस्त्रैश्च विबुधश्रवान् अदे अदृश्यन्त सञ्चन्नः सरचालः समन्ततः पुङ्गाणुपुङ्गपतिते ज्योतिंशिव नवो गणैः अदेः शस्त्रास्त्रावर्षौका ह्यासेतुः सुरसैनिकान् चिन्नः सिद्धपदेः देवैर्लघुहस्तैः सहर्षता अदक्षिणास्त्रशास्त्रौका गिरिशृङ्गं त्रमोबलैः अप्यवर्षन् सुरबलमचिच्युतश्चांश्च पूर्ववत् दानक्षदान् स्वस्तिमदो निशाम्य शस्त्रास्त्रभोगैरथ रुद्रनादः त्रमैर्तृषद्भिर्विविधात्रिशृङ्गैर् अभिक्षतांस्तत्र सुरेन्द्रसैनिकान् सर्वप्रयास अभवन् विमोघः कृता देवगणेश दैत्यैः कृष्णानुकूलेषु यदा महत्सु शत्रुः प्रयुक्तः ऋषधि वृक्षवाचः देवस्वप्रयासं वेदतमो निरीक्ष्य हराभक्ता हरियुक्तदर्भाः पलायनायाजिमुखे विसर्जः पतिमनस्ते अधुर अर्थसाराः तत्र असुरांस्तान् असुर अनुगान् मनसे पदा पदप्रक्ष पपाशयेदत् पलायिदं प्रक्ष बलं च भक्नम भयेन तीव्रेण विहस्य वीरः हालपन्नां वचरां मनस्विनाम् उवाच वाचम पुरुषप्रवीरः एव प्रचित्ते नमसे पुलमन् मयानर्वञ्चम्बर मे शृणुत्वं यादृश्य मृत्यत्रव एष दर्पतः प्रतिक्रिया कस्य न चेह क्लुप्ता लोक यशश्चाद तदो यदि ह्यमुं होणाम मृत्युं न वृणीतयुक्तं तौ सम्मदाविह मृत्युदुराभौ यत् ब्रह्म सन्धारणया जिदासहो खले परं यो खरदो विजह्यात् यतक्रनीर्वीरसये अनिवृत्तः श्रीहरे नमः शरणं गोविगाजनस्तु गोविंद गोविंद अधेगादशत्यायः शिशुवाच दैवं संसदो धर्ममवशः प्रत्युरचेतसः नैव कृष्णन् भयत्रस्तः पलायन परान्तपः
विसर्जमानं प्रदनाम् आसुरीम् असुरशवः कालानुकूले स्त्रीविदर्शहि काल्यमानमनादवत् दर्शपादप्यत संवृत्तः इन्द्रशत्रुरमर्षितः। तान् निवार्योजसा आलसने निर्पत्स्येदमुवाचः किं वः उच्यते मादधावद्भिः पृष्ठदहतैः न हि भेदवतः श्लाघ्यः न स्वर्ग्यसौरमाननाम यदि वः प्रदने सत्तासारम्भः शुल्लगा हृदि अक्ले तिष्ठदस्मामत्रं मे न चेत् राम्यसुखे स्पृहा एवं सुरगणं कृतः पेशयन् वपुषा रिवन् प्रणदद् सुमहाप्राणो येन लोका विचेतसः तेन देवगणः सर्वे वृत्रविस्फोटनेन द्वै निवेदमुच्यतः भूमः यदेवाशनेन हदः ममत्तपत्यं सरसैन्यमातरं निमीलिताक्षम रणरङ्गे दुर्मतः वां कम्बयन् उच्यतशूल ओजसा नारं योधपदिर्यदोन्मतः वलक्यदम्बज्जतर अत्यमर्षितः स्वसत्रवे वित्रपदे महागदां चक्षैवताम् आवदतिमसुदुत्सहं चक्रः वामेन खरेणिलयः स इन्द्रशत्रुकविदः पुरुषं तयः महेन्द्रवाहं कदयोक्रविक्रमः जहाणकुम्भस्थल उन्नतन्नमृतेः तत्कर्म सर्वे समभोजयन् नृप ऐरावतो तत्र कदाभिमृष्टो विहृन्नितो अत्रिः कुलिसाहदो यदा अवासरत्भिर्नमखः महेन्द्रो सहेन्द्रो मुञ्चनसुक् शब्दधनुप्रसात्तः न सन्नवाहाय विषण्णचेतसः प्रायुङ्क्त वो यस कदा महात्मः इन्द्र अमृतस्यान्तिकराभिमर्श वेद व्यतक्षदवाहो वाहो वेद व्यतक्षदवाहो अवदस्ते सदं नृपेन्द्राः व काम्यया रिवं वज्रायुधं प्रातःहनं विलोक्य सदं नृपेन्द्राहौ वाकाम्यया रिवं वज्रायुधं प्रातःहनं विलोक्य स्मरं च तत्कर्म रसंसमंहः शोकेन मोहेन हसञ्जगाद रुद्रवाच दृष्ट्या भवन में समावस्थितो भृगुर्यो ब्रह्मः गुरुः भ्रातृः च दृष्ट्यान्द्रणो अद्याहम् असत्तमत्वया मच्छुनिर्विण दृशत् तदाचिरात् यो न अखिलजस्य आत्मविदो प्रजादिर्पुनरभावस्य च दीक्षितस्य दृश्यप्यगर्गेण शिरांस्यवश्चत् पशोरिवाघरण प्रणः स्वर्गकामः हरे श्री दया कीर्तिर्वज्जितं त्वां स्वकर्मणः पुरुषादैश्च गर्ह्यं कृच्छनः मच्चोल विभिन्न देहम् अस्पृष्ट भग्निम समदन्ति कृत्रः अन्यस्तु अन्य अनिये देह दशं समज्ञा ये क्षित्यतः अस्त्राः प्रहरन्ति मह्यम तैर्बोधनादन सकणन निषाद त्रिशूल निर्भिन्न गलेर्न यजामि अदो हरे महे कुलिसेन वीरहर्ता प्रमत्यैव शिरो यदि तत्र ऋणोबोध परिम विदायः मनस्विनम पातरज प्रपत्स्ये सुरेशकस्पन्न हिनोषि भद्रम प्रहस्थितः वैरिणि मय्यमोघं मा संशयिष्टा न तदेव वज्रम स्या निष्फलम श्रवणार्थे याञ्छ्या अन्वेषवज्रस्तवः सकलतेजसः हरे तदीच्यस्तपसा च देजितः देनैव शत्रुं जहे विष्णुयन्त्रितो यदो हरिर्विजयः श्रीगुणास्ततः अहं समादाय मनो यदा अह सङ्घर्षणस्तच्चरणावलविन्ते त्वद् वज्ररंहोल् ललित ग्राम्यपाशो गदिम मुणोर्यां यापवित्तलोकः पुंसां खलेघान्तर्यां स्वगानाम या सम्पदः दिभिः पुमो रसायाम न राधियत्तेषबुद्धेक आदिर्मद खलिर्व्यसनम सम्प्रयासः त्रैवर्गिकायास विखादम् अस्मत् पदिर्विदत्तः पुरुषस्य शक्रः तदो अणिमेयो भगवत्प्रसादो यो दुर्लभः अहिंसनगोचरो अन्यैः अहं हरेदः तदो अणिमेयो भगवत्प्रसादो यो दुर्लभो अहिंसनगोचरन्यैः अहं हरेदपपादैक मूलदासानुदासो बविदास्पभूयः मनस्मरे दासो बधिर्गुणांस्ते
गृणीत कर्म कर्म करोति कायः न नागपश्च न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिरवुर्भवं च वा न योगसिद्धिरवुर्भवं वा समञ्जसत्पापरहियकाङ्क्षे अजातपक्षा इव मातरं खगः स्तन्यं यदा वत्सतराक्षुदात्तः प्रियं प्रियव पृषदं प्रसन्नः मनारविन्दाक्षततुक्षते त्वां अमोत्तमश्लोकजनेषु सत्यं संसारचक्रभ्रमतस्वकर्मभिः तन्मायि आत्मात्मजतारगेहेषु आसक्तचित्तस्य न नादभूयात् न नादभूयात् श्रीमद्भागवते महापुराणे वित्रस्य उपदेशो वित्रस्य इंद्र उपदेशो नाम नाम एकादशाध्यायः श्री नमः सर्वेश्वराय नमः गोपिकार्जुन स्मरण गोविंद गोविंद अदत्वादशाध्यायः ऋषिवाच एवं जुहासं जप देहमाजं नृत्यं बलं वैज्ञानमन्यमानः स्वलः प्रकृत्याप्य वदत् सुरेन्द्रं यदः महापुरुषं कैडभो अप्सु तदो युहान्ताग्नि कठोरजिह्वम् आवित्य स्वलम् तरसा सुरेन्द्रः क्षिप्तः महेन्द्राय विनत्य विरहो हदो असि पापेति वृषा जगाद क आवदत् तत् विचलत् गृहोल्कवत् निरीक्ष्य दुष्प्रेक्ष्यम् अजात विक्लवः वज्रणवज्रहे शतपर्वणाच्चिनत् भुजं च दस्योरघराजभोगम चेन्नई के बाहु परिगण वित्रः संरप्त असत्य प्रहीद वज्रम हणो तदाडेन्द्रम अधामरेवं वज्रम च हस्तन्यपतन् महोनः तत्रस्य कर्मादि महात्पदं तत् सुरासुराश्चारण सिद्धसङ्गाः अभोजयंस्तत् पुरुहोद संकटं निरीक्षः सेदि विजकृषुर्पुषम् इंद्रण वज्रम चक्रुहे बलच्युतश्च्युतम स्वहस्तात् हरिसन्निधौ पुनः तमः वृत्वा हरिहरात्तवज्रो जहेश्वशत्रं न विषादकालः योत्सदम कुत्र चिदाददायि नाम जय सदैकत्र न वै परात्मनाम विनयमुत्पत्तिलयस्थितिस्वरं सर्वज्ञमाद्यं पुरुषं सनातनं लोकसफलः यस्य महे स्पसन्ति व्यवसावशे त्यजायवः शिचा वत्तसकालः इककारणम् ओजसः बलं प्राणममृतं मृत्युमेव च तमज्ञाय जनो हेदुमात्मानं मन्यते जडम् यदा तारमयी नारी यदः यन्त्रमयो मृगः एवं बोधाने भगवन् ईशतन्त्राणि वित्ति भोः पुरुष प्रकृति व्यक्तमात्मा बोधन्त्रयाशयः शक्नुवन्त्यस्य सद्गातः न विनः यदनुग्रहात् आवित्वान् एवम् आत्मानं मन्यते अधीशमीश्वरं बोधिः सृजति बोधानिः रसदेतानि तैः स्वयम् आयुष्यकीर्तिरैश्वर्यम् आयुषि च पुरुषस्य या भवन्त्येव हि तत्काले यदा निच्योर्विभजयाः तस्मात् हीर्ति यशसोर्जयापजयोरपि समस्यात् सुखदुःखाभ्याम् मृत्युर्जीवितव्योस्तदा सत्त्वरजस्तमिति प्रकृतिनात्मनो गुणः तत्र साक्षिणमात्मानं यो वेद न स वर्त्यते पश्य मम विर्जितं चक्रवृक्नः युधं भुजम् अमृते कडमाणं यथा शक्ते तव प्राणाजिहिषया प्राणक्लहो अयं समर्ह स्वक्षवाहनासनः अत्र न ज्ञायते अमुष्यः जयो अमुष्य पराजयः शेषगोज इन्द्रवृत्तपशः शुप्तः गदालीकम् अभोजयत् प्रहीतवज्रः प्रहसंस्तमाः कदविस्मयः इन्द्रोवाच अहो दानवसित्तासेव यस्यते मदिरित्रशे भक्तः सर्वात्मनात्मानं सुहृदं जगदीश्वरं भवान्नदाशिन् मायां वैष्णवीं जनमोहिनीं यत् विहायासुरं भावं महापुरुषदां गतः स्कल्पितं महताश्चर्यं यत् रज प्रकृतिस्तव वासुदेवे भगवतिः सत्त्वात्मनि दृढामतिः यस्य भक्तिर्भगवतिः हरोः निश्चयसेश्वरे विक्रीडित अमृताम्बोधौ किं शत्रुहे कादुगोतकैः शेषुवाच इति ब्रुवाण अन्योन्यं धर्मजिज्ञासया नृप युधादेह महावीर्यावेन्द्रवृत्रव युधाम्बतीः आवित्य परिकमृतः काष्णायासम् अरिन्तमः यन्त्राय प्राखिनत्तु घोरं वामहस्तेन बालिश साधुवृत्तस्य परिकं करं च करभोपमं चिच्चेद्विकपत् देववज्रेण सदपर्वणा द्वाभ्याम् उत्कृतमूलाभ्याम् अभो रक्तशवो असुरः छिन्नवक्षा यदा गोत्रः स्वात् गात्रे पृष्ठो वज्रना हतः कृत्वातरां हनुम भवो दैत्यो दिव्यत्वराम हनुम अभो गम्भीरवक्त्रेण
लेलि होल्पण जिह्वया दंष्टाभिः कालकल्पाभिर्प्रसन्निभः जगत्त्रयम् अधिमात्रम् आहाकाय आक्षिपंस्तरसा गिरिन् गिरिरट् पादचारीव पत्यम निर्जरयन् महिम चक्रसस्स समासत्य वज्रणम सहवाहनम महाप्राणो महावीर्य महासर्प इव त्रिवम तत्रगस्तम तमालक्ष्य स प्रजापतियुत्सरः आगष्टमिति निर्विण्ण चुक्रुषुः स महर्षयः यज्ञाप्यसुरेन्द्रः न ममारोदरम न ममारोदरं गतः महापुरुषसन्नत्तो योगमाया बलेन च दत्त्वा वज्रण तत्कुष्ठिं निष्क्रम्य बलभित्त विभुः उच्चकर्ते सरस्वतुर्गिरिशृङ्गमिवौजसा वज्रस्य तत्कन्दर्पासुवेग दन्तं समन्तात् परिवर्तमानः न्यपादयत् तावत् अहर्गणेन यो दिशामयेन वार्त्रहत्ये पदाचके तुन्दभयो विनयदुर्गन्धर्वसिद्धः समहर्षिसङ्गाः वात्रर्कलिङ्गेस्तमभिष्टुबाणा मन्दिरमुदा कुसुमिर् अप्यवर्षन् वृत्तस्य देहान् निष्क्रान्तम् आत्मज्योतिररिन्तमः पश्यतं सर्वलोकानाम् अलोघम समपत्यते श्रीहरि नमः श्री नमः गोपिकार्जुनस्मरण गोविन्द गोविन्द अदत्रयोदशोऽध्यायः श्रीवाच वृत्तिहते त्रयो लोकः विनः शक्रेण बोधित सबालह्यभवन सत्यः विज्वरः निवृत्तेन्द्रियः देवश्री पितृपोदनहेत इत्यदेवानुखा स्वयं परिचक्मोस्पदिष्ण्यानि ब्रह्मेशेन्द्रादयस्ततः राजवाच इन्द्रस्यानिवृतेर्हेतुं शोधमिच्छामि भो मुने येन सन्न सुखिनः देवा हरे दुःखं कुदा भवत् श्रीवाच वृत्रविक्रम संविघ्नः सर्वे देवः सहर्षिभिः तत्पदाय अत्रयन्निन्द्रम नैचत्यभेदो बृहत्पदात् इन्द्रवाच श्रीभो जलत्रमैर्येनो यस्वरूपवतोद्भवं विभक्तम् अनुकृष्णद्भिर्तत्र हत्यां क्व माज्म्यहम् श्रीवाच ऋषयस्तत्त्वभागन्य महेन्द्रम् इदम् अपूर्वन् याजयिष्यामि पत्रन्ते हयमेदेनमास्मभैः हयमेदेन पुरुषं परमात्मानम् ईश्वरं दृष्ट्वा नारायणं देवं मोक्ष्यसे अभि जगत्पदात् ब्रह्मः पितरः गोप्नः मातरः आचार्यः गवान् स्वादः पुल्कसुखो अपाभिः सुत्यरन् यस्य कीर्तनात् तमस्ममेतेन महामगेन सत्तान्वितो अस्माभिरनुष्ठितेन हत्वापि सब्रह्मचराचरं त्वं न लिप्यसे किं कलनिग्रहेण शेषुवाच एवं सञ्चोदितः विप्रमदत्वान् अहणत्रिवं ब्रह्म हत्य तस्मिन् आससात् वृषागविम दयन् सह स्मासहत् दापम निर्वृतिर्नाम उमाविशत् निर्वृतिर्नाम उमाविशत् हरिमन्तं वाच्यतम प्राप्तं सुखयन्त्यपि नो गुणाः तां तदर्शानुधावन्तिम चाण्डालिमेव रूपिणीम जरयः वेपणाङ्गिम यक्ष्मकृस्ताम् अशुक्पडाम् ईर्यः परितान् केशंस्तिष्ठतिष्ठेति भाषिणीम मेनकन्त्यासुगन्तेन कुर्वतीं मार्गदूषणम् अभवकदोदेश सर्वः सहर्षाक्षो विशाम्पदे राहुदेशं दिशत्वर्णं प्रविष्टो नृपमानसं स आवसन् पुष्करणालतन्तून् अळप्तभोः यदिहाग्निदूतः वर्षणे सहर्षम् अलक्षितान्तः स चिन्तयन् ब्रह्मपदात् विमोक्षं तावत्रिनाकं लोक्षः शशास इत्यादव योगफलानुभावः स सम्पदैश्वर्यम् अदान्तबुद्धिरेदस्थिरश्चां कदिमिन्द्रपत्न्या तदो गदो ब्रह्मगिरोपक्षूद कृतं वरद्यान् निवारिदागः आवस्तु दिग्देवतया अदोजस्तं नाप्यभूतविदं विष्णुपत्न्या तं च ब्रह्मर्ष्याप्यत्यः हयमेदेन भारतः यदावत् दक्षयां चक्रुः पुरुषाराधनेन अध्यज्यमाने पुरुषे सर्वदेव मयात्मनि अश्वमेधे महेन्द्रेण विदते ब्रह्मवादिभिः सवित्वाष्टवदः भूयानभिः पापचयो नृपः एतस्तेनैव सुन्यायः निखारैव वारुणः स वाजमेदेन यथोदितेन यदायमानेन बलिचिमिश्रैः यष्पादियज्ञं पुरुषं पुराणं यन्त्रो महानास्य विदूतपापः
इदं महाख्यानम् अशेषवापणं प्रक्षालनं तीर्थपदानि कीर्तनं भक्तिश्रयं भक्तजनानुवर्णनं महेन्द्रमोक्षं विषयं मरुत्वतः पडेयुराख्यानमिदं सदा बुधः शृण्वन्त्यदः पर्वणीन्द्रियं धन्यं यशस्यं निखिलागमोचनं ऋभुञ्चयं स्वस्तेनं तदायुषं श्री हरे नमः शर्म शर्म गोपिकार्जुनस्मरणं गोविन्द गोविन्द श्रीमद्भागवते महापुराणे परमहंससंहितायां अष्टस्कन्धे इन्द्रविजयो नाम त्रयोदशाध्यायः श्री हरे नमः शर्म शर्म गोपिकार्जुनस्मरणं गोविन्द गोविन्द सीतापदे राम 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 श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद அடுத்தது அத சதுர்தசோ அத்தியாயः ஸ்ரீமத்பாகவதம் ஷஷ்டஸ்கந்தம் 6வது ஸ்கந்தம் 14வது அத்தியாயம் பாராயணம் பண்ணோம். अद चतुर्दशाध्यायः परीक्षितुवाच अजस्तमः स्वभावस्य ब्रह्मन् वृत्तस्य पापणः नारायणे भगवतिः कथमासीत् दृढामतिः देवानां सत्त्वानां ऋषीणां चामलात्मनां भक्तिमुहन्तचरणेन प्रायणोपचायते अजोभिः समसङ्ख्यातः पार्थिवैरिह जन्तवः देशं यः केचन हन्ते शैव वै मनुजादिकः प्रायुः मुमुक्षवस्तेषां केचनैव तजोत्तम मुमुक्षूणां सकस्येषु कश्चिन्मुच्येत सिद्ध्यति मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुने तत्रस्तु स कथं पापः सर्वलोकोपतापनः यत्तन्दृढमतिः कृष्णः आसीत् सङ्ग्राम उल्पणे अत्र नः संशयो ब्रूयात् श्रोतुं कौतूहलं प्रभो यः पौरुषेण समरः साक्षामादोषयन्त् सुदवाच परीक्षदाद सम्प्रश्नं भगवान् बातरायणः निसंजः सत्यतानस्य पदिनन्त्यवशब्रवीत् शेषगोवाच शृणुष्वापहितो वाजाजने यदिगासमेमं यदा श्रुतं त्वयि वायण मुखान् नारदात् देवलादपि आसीत् राजा सार्वभौमः सुरसेनेषु वैन्द्रुव छत्रकेतुर्दिह्यादहो यस्यासीत् कामधुङ्महि तस्य भार्या सहस्राणि दशापवन् सान्दानिकश्चापि ध्रुवो न लेभे तासु सन्ततिं पूर्वौदार्य वयो जन्म इत्यैश्वर्य श्रियादिभिः सम्पन्नस्य गुणैः सर्वचिन्ता वन्द्यापदेराभूत् न तस्य सम्पदः सर्वा महिष्यः वामलोचनः सार्वभौमस्य उश्चयमाभवन् प्रीतिहेतवः तस्य यदा तु भवनम् गिरा भगवान् ऋषिः रोगानचरन् उपगच्छत् चतुर्षया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः तदादित्यमुपासीदत् सुखासीनं समाहितः महर्षिस्तमुपासीनं रक्षया वणदं श्री ऋषिदौ अधिपूज्य महाराज समाभाष्येदम् अब्रवीत् निगिरवाच अभिधेयाणामयेन स्वस्ति प्रकृतीनां तदात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजाभिः सप्तभिः आत्मानं प्रकृतिष्वत्ता यदा यशया अप्नुयात् राक्षसः तथा प्रकृतिः नरदेवा हितातयः अभिदरः प्रजामत्यः भृत्या सैन्यो मन्त्रिणः पौरः जानपता भूपः आत्मजा वशवर्तिनः यस्यात्मा स्यात् सर्वे तद्वशगा इमे भोगसफलाः यच्छन्ति सर्वे बलिमतन्त्रिताः आत्मनः प्रियते अनात्मा अर्धस्पदये भव लक्ष्ये आलुप्तकामं त्वां चिन्तयां सफलं मुखम् एवं विकल्पितः राशिन विदुषः मुनिनापि सह प्रश्रया प्रणताभ्यः प्रचाकामस्तदो मुनिं चित्रगद्रुवाच भगवन् किं न वेदमतभक्त्याणसमाधिभिः योगिनः तस्त पापानां बहिरन्तः शरीरेषु तदापि पृच्छतो ब्रूयं ब्रह्मण्णात्मनि विचिन्तितं भवदविदुषश्चाभिः चोदितस्तत्तनुज्ञया लोकपालिरभिप्राप्त्यः साम्राज्यैश्वर्य संवतः न नन्दयन्त्यप्रजं मम शत्रुकामपि कामम् इवापरे हतबाह्य महाबाहपूर्वैः सकगतं तमः यदा तरेम दुस्तरं
पर्यतत् विदेहिनः शेषगोवाच इत्यतितः स भगवान् प्रबालब्रह्मण सदः श्रवयित्वा चरं त्वाष्टं त्वाष्टारम् अयजत् त्रिभुः चेष्टाश्रेष्टाचार्या राज्ञो महेशीनं च भारत नाम्ना कृतत्यतस्तस्मै तस्यै यज्ञचेष्टमदात्तत्वजः अदाहन्तुपतिं राजन भविदैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यं यदि ब्रह्मसुदो ययौ सापि तत्प्रासनादेव चित्रकेतुरधारयत् गर्भं कृतत्यते देभिः कृत्तिकाग्निरिवात्मजं पश्यानन्दनं गर्भः शुक्लपक्षयोडभः पवृतः सूरसेनेश तेजसा सनकनृप अधकाल उपावृत्ते कुमारः समचायत जनयन् स्वरसेन नम शृण्वताम परमं मुदं पृष्ठो राजः कुमारस्य स्नाश्रातः शुचिरलङ्कृतः वाचयित्वाशिषो विप्रहि कारयामास चातकं देव्य हिरण्यं च रजतं वासांश्चाभरणानि च रामन् हयन गजन प्रातत् तेन नाम अर्बुदानि षट् भवर्ष काम मन्देषां पर्जन्यैव देहिनां धन्ययशस्यम् आयुष्यं कुमारस्य महामनः तत्सलप्तात् राजेशस्तनये अनुदिनं पितुः यदा न स्वस्य गच्छाप्ते तने स्नेहो अन्ववर्तते मादुस्तादितराम पुत्रः स्नेहो मोह समुद्भवः उदयत्तिः सपत्नीनां प्रचाकामज्वरो अभवत् क्षेत्रगोदम् अधिप्रीतिर्यदा दारः प्रजापतिः न तदान्येष संजज्ञः बालं लालयतुहान्वहं ता पर्यतप्यन्नात्मानं गर्हयन्त्यो अप्यसूयया आणवत्येन दुःखेन राज्ञः अनादरणेन च दिक्प्रजामस्त्रियं पावं पश्चाग्रह सम्मदां स्वप्रजाभिः सपत्नीभिः दासीमेव तिरस्कृतां दासिनं खानु सन्तापः स्वामिनः परिचर्यः अभीक्ष्णमलप्तमाननम दास्यः दासीपतिर्दुर्भगाः एवं सन्तह्यमाननम सपत्न्याः पुत्रसम्पदा राज्ञ असम्मतवृत्तीनां विद्वेषः बलवान् अभूत् विद्वेषनष्टपदयः स्त्रियोः दारुणचेतसः करं तदुः कुमाराय धर्मशः नृपतिं प्रदत्यतिरजानन्ति सपत्नीनाम् अहं महत् श्रुतये वेदसञ्चिन्त्यः निरीक्षः व्यचरत् गृहे शयनं सुतिरं बालम् उपतार्य मनीषिनी पुत्रमाणय मे पत्रः इति तात्रिम् अचोदयत् स शयनम् उपव्रजः दृष्ट्वा चातारलोचनं प्राणेन्द्रिय आत्मविस्त्यक्तम् अदास्मित्यवदत् भुवि तस्यास्तदा आगण्यः वृषातुरमस्वरमग्रन्थ्यः करां यामुर उच्चकैरवे प्रविश्य रक्तिः परया आत्मजान्तिकं ददर्श बालं सकसा मृतं सुदम अवादमोह परिवृत्तया शुचा ममोह विपृष्टशिरोर्हाम्बरा अदो नृपान्तपुरवर्तिनो जना नराश्च नार्यश्च निशम्य क्रोधनम् आहत्य तुल्यव्यसनाः सुदुःखिताश्च वडिकं सरुरुदुःपदागसः शत्रुमृतं पुत्रमालक्षितः अन्तकं विनष्टदृष्टिः प्रबदन स्खलन पदी स्नेहान बंधयति तया शुच वृषम विमूर्छितो अणुप्रकृति त्यजैर्वृतः अपादबालसित्सपादमुरः मृतस्य विश्वास्त शिरोरुहाम्बरः दीर्घं श्वसन बाष्पकलोपरोदतो निरुत्तकण्ठो न शशाकभाषितं पदिं निरीक्ष्योरु सुचार्पितं ततः मृतं च कालं मृतं च बालं श्रुतमेकं सन्ततिं जनस्य रक्तिः प्रकृतिश्च श्रुतृजं सदे तथा न निरलापचित्रता स्तनद्वयं कुङ्कुमखन्तमण्डितं निषिञ्चते चाञ्चन बाष्पनिबिन्दुभिः विहित्य केशन विगलत्सजत् श्रुतमविशुचोच्च चित्रं कुलदेव सुस्वरम् अहो विधातस्त्वम् अदीव बालिशो यस्त्वात्म सृष्टिप्रतिरूपं विहसे अरे अणुजीवत्यपरस्य या स्मृतिर्विपर्ययश्चेत्त्वमसि ध्रुवपरः न हि क्रमश्चेदिह नित्यजन्मनोः शरीरिणामस्तु तदा आत्मकर्मभिः
यस्नेहपाशे निज सर्गवृत्तये स्वयं हृदस्ते तमिमं अवृच्छसि त्वं दादनास्कसिच्च मां कृपणाम् अनाथां त्यक्तं वचक्ष्वः पितरं तपसोः दप्तम् अंजस्तरम भवदा परिचस्तरम यत् त्वान्तं न याह्यागरुणेन यमेन दूरम उत्तरसताद यमे शिशवो वयस्यास्त्वम् आह्वयन्ति द्रवणन्तन संविहत्तम सप्तचरम शशनया च भवान् परेदः वंशस्तनम विपसच हरनः स्वगानाम नाहं तनोज ततुषे हदमं कलातेः मुक्तस्मिदं मुदितवीक्षणम् माननाब्जम किं वह गतो अस्यावण अन्वयम अन्यलोकम नेदो अकृणेन न शृणोमि कला गिरस्ते शिशुवाच फलवन्त्यामृतं रत्नमिधिः चित्रविलापणैः चित्रकेतुर्वृषं तप्तः मुक्तखण्डो रुरोधः वयोर्बलवतः सर्वे तम्बत्योऽस्य तदनुव्रतः रुदः स्मरः राजः सर्वमासीत् अचेतनम् एवं कस्मलमावण्णम् हस्तसंचमणायगम ज्ञात्वाङ्गिरा नामः मुनिराजकाम स नारदः। श्री हरि नमः श्री नमः जय जानिका तस्मन् जय जय राम वो भी आज गोविंद गोविंद आंजनेय स्वामी की जय। अथ पंचदश अध्याय श्री सुगवाच वो चतुर्मृतको पान्ते पतितं मृतकोपमं स्वाहा विबोधं राजानं बोधयन्तव सदुक्तिभिः वयं स्यात् तव जाजन्त्र भवान् यमन शोचति त्वं चास्य कथमः सृष्टव पुरेतानि मतः परम् यदा प्रयान्ते संयान्ते स्वोदवेकेन बवालुकाः संयुज्यन्ते वियुज्यन्ते ततः कालेन देहिनः यदा दानासु वै दानः भवन्ति न भवन्ति च एवं बोधेषु बोधानि चोदितानि समायया वयं च त्वं च ये चेमे तुल्यकालश्चराचरः वयं च त्वं च ये चेमे तुल्यकालश्चराचरः जन्ममृत्योर्यथा पश्चात् प्राङ्नैवम् अधुनापि भोः भूतबोधानि बोधशः सुजत्यावधि हन्ति च आत्मसृष्टिर् अस्वतन्त्रैर् आणवेक्षो अभिबालवत् आत्मसृष्टिर् अस्वतन्त्रैर् आणवेक्षो अभिबालवत् देहेन देहिनः राजन देहादेहो अभिचायते बीजादेव यथा बीजं देह्यर्थ इव शाश्वतः देहदेहि विभागो अयम् अविवेककृतपुरः जातिव्यक्तिविभागो अयम् यदा वस्तुनि कल्पितः शिशुवाच एवं आश्वासितो राजः चित्रकेतु तुजोक्तिभिः प्रम्रज्य पाणिनः वक्त्रम् आदिम्लानम् अभाषत राजवाच कौ युवां ज्ञानसम्पन्नः महेष्टोच्च महीयसम् अवतुर्देन वेषेण गूढाविह समागतो चरन्ति ह्यवणौ कामं ब्राह्मणः भगवत्प्रियः मातृसंग्राम्यबुद्धिनाम बोधयोन्मत्तलिङ्गिनः कुमारनाथः रघुरङ्गिरा देवलोसितः अवान्तरदमभ्यासः मार्कण्डेयो अध गौतमः वसिष्ठ भगवान् रामः कपिलः बादरायणिः दुर्वासः याज्ञवल्क्यस्य जातकर्ण्यस्तदा आरुणिः रामसश्चवणो ततः आसुरिः स वदञ्चलिः ऋषिर्वेदशिरा बुद्ध्यः मुनिः पञ्चशिरास्तथा हिरण्यनाभ कौसल्यः श्रुतदेव ऋतत्वचः एते परेच्य सिद्धेशश्चरन्ति ज्ञानहेतवः तमात्युवां काम्यपसर्वम मोडतीय प्रभु अन्ते तमसि मग्नस्य ज्ञानदेव उदीर्यताम् अंगिरा उवाच अहं ते पुत्रकामस्य पुत्रदा अस्मि अंगिरा नृप एष ब्रह्मसुदा साक्षात् नारदो भगवान् ऋषिः एतं त्वां पुत्रस्वगनः मग्नं तमसि दुस्तरेः अदर्कम् अनुस्मृत्य महापुरुषगोचरम् अनुग्रहाय भवतः प्राप्तो आवामिह तव ब्रह्मण्यः भगवत्भक्तः नावसीदुमर्हति तदेव ते परं ज्ञानं तथा मे गृहमागतः ज्ञात्वान्यापि निवेशम् ते पुत्रमेव तदावहम् अधुना पुत्रनाम तावहो भवदैव अनुभूयते एवं तारगृहारायः विविधैश्वर्य सम्पदः सप्तादयस्य विषयश्चल राजविभूतयः महिराज्यं बलं कोशो भृत्यामात्याः सुहृज्जनः सर्वैः सुरसेनैः शोकमोहभयात्रिताः गन्धर्वनखरप्रज्ञः स्वप्नमाय मनोरथः दृश्यमाणा विना तेन न दृश्यन्ते मनोभवाः कर्मविद्यायतो नानाकर्माणि हि मनसो अभवन् अयं हि देहिनो देहो द्रव्यज्ञानक्रियात्मकः देहिनो विविधक्लेश सन्दाभकृत् उदाहृतः अस्मस्वस्तेन मनसः विमृश्यः गरिमात्मनः त्वयिते ध्रुवार्थविसम्भं तेजोपसममाविश
तेजोपशममाविश अर्धवच एदा मंत्रोपनिषदम प्रतिश्च प्रयदो मम यां धारयन् सप्तरात्रात् दृष्टा संघर्षणं प्रभुमं यत्पादमूलमुपसृत्य नरेन्द्रपूर्वे सर्वाधिक ब्रह्ममिमं तृतीयं विसृज्य सस्य तदीयम् अदुलान अधिगम महित्वं प्रावुर्भवानपि परं न चिरातुवैदि श्री हरे नमः शरण शरण नमः गोपिकाचरणस्मरणं गोविन्द गोविन्द आदषोडशोऽध्यायः श्रीशुवाच अददेव ऋषिराजन् सम्भरेतम ध्रुवात्मजं दर्शयित्वेति होवाचः न्यादीनाम् अनुशोचितां नारदोवाच जीवात्मन् पशुपत्रन्तेः मातरं पितरं च देः सुहृदः बान्धवस्तप्तः शुचः त्वत्हृदया प्रशम काले वरं स्वम् आविश्य शेषमायुः सुहृत्कृतः वंशोभाखान् पितृभक्तान् आदिदिष्टान् नृपासनं जीववाच कस्मिन् जन्मञ्जमे मह्यं पितरो मातरो अभवन् कर्मब्राह्म्यमाणस्य देवतिच नृयोनिषु बन्धुज्ञादि हरिमध्यस्थं मित्रोदासीन भवित्वशः सर्व एव हि सर्वेषां भवन्ति क्रमशो मितः यदा वस्तुनि पुण्यानि क्षेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवयोनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो यनित्यो दृश्यते नृषु यावत्यस्य हि सम्बन्धो ममत्वं तावदेव हि एवं योनिकतो जीवः स नित्यः निरहङ्कृतः यावच्चत्रोपलप्येदः तावत् स्वत्वभिः तस्य तत् एष नित्याव्ययः सूक्ष्मदेशः सर्वाश्रयस्वदृक् आत्ममाया गुणैर्विश्वम् आत्मानं सृजति प्रभुः न ह्यस्य आदिप्रियः कश्चन न अप्रिय स्वपरो अभिवा एकसर्पतिकां द्रष्टा कर्तॄणां गुणदोषयोः नादत्तात्मा हि गुणमनदोषं न क्रियाबलम् उदासीन पदासीनः परावरदृगीश्वरः शिशुवाच इत्युतिर्वगतो जीवः न्यादयस्य तस्य दे तथा निष्पदमुचः शोकं चित्वा आत्मस्नेहः शृङ्खलां निसत्य न्यादयो न्यादिर्देहं कृत्वोचिता क्रियः तत्यजम् स्नेहं शोकमोहभयातीतं बालज्ञः व्रीडितस्तत्र बालहत्यहतप्रभाः बालहत्याव्रतमचेरुर् ब्राह्मणे निरूपितं यमनाय महाराज स्मरन्त्यो त्वचभाषितं स यत्नं परिपुत्तात्मः चित्रकेतुत्वजोक्तिभिः प्रशान्तकोपान् निष्क्रान्तः सरभङ्गादिवस्तिपः पालिन्त्यम विधिवत् स्नात्वा कृतपुण्यजलक्रियः मौनेन संयतप्राणो ब्रह्मपुत्रो अवन्ततः आयुधस्मै प्रपन्नाय भक्ताय प्रेतात्मनेः भगवन्नारदप्रीतः विद्यामेदमुवाचः ओं नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रत्युम्नाय निरुक्ताय नमः संघर्षणाय च नमो विज्ञानमात्राय परमानन्तमूर्तये आत्मारामाय शान्ताय निवृत्तद्वैतदृष्टये आत्मानन्द अणुबुद्ध्यैव न्यस्तशक्त्योर्मये नमः ऋषिकेशाय महदे नमस्ते विश्वमूर्तये वजस्सुबलदे अप्राप्य एको मनसा सह अनामरूपचिन्मात्रः स्वाव्यान्न सत्सत्परः यस्मिन्निदं यतश्चेदं दृष्टत्यप्येति जायते मृण्मयेष्विव मृज्जादि तस्मै ते ब्रह्मणे नमः यन्नं दुष्प्रशन्ति न वितर्मणोबुद्धीन्द्रिय आसवः अन्तर्बहिश्च वेदम् व्योमवत्तन्नदो अस्म्यहं देहेन्द्रिय प्राणमनोधियो अमि यदं स वद्वित्ताः प्रचरन्ति कर्मसु नैवान्यतां लोहमिवा प्रदत्तं स्थानस्य तत् दृष्टपदेशमेदि ओं नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सकल सत्वत परिवृढ निखर कमलकुट्मलोपलालितं शरणरविन्दयुगल परम परमेष्ठिं नमस्ते शिशुवाच भक्तायेतां प्रपन्नाय विद्यामादिश्य नारदः ययौ अङ्गरसा साकं दामः स्वयं भवं प्रभो चित्रकेतुस्तु विद्यां तां यदः नारदभाषितां तारयामास शब्दाहम् अपक्षः सुसमाहितः अधश्च शब्दरात्रन्तः विद्ययः दाद्यमाणया विद्याधराधिपत्यं स लेवे अप्रतिहतम् नृपः तदा कतिपयाहोभिर्विद्यये तमनो गतिः जहाम देवदेवस्य शस्य चरणान्तिकम् मृणालगौरं सिदिवाससमस्मरत् किरीटकेयूर कडितकङ्कणं प्रसन्नवक्त्रारुणलोचनं मृतं तदर्शसिद्धे स्वरमण्डले प्रभुं तत्तर्शनत्वस्तसमस्तकिल्पिषः स्वच्छामलान्तकरणो अप्ययान्मुनिः प्रवृत्तभक्ते प्रणयाशुलोचनः सहृष्टरामाणम् अदादि पुरुषं
स उत्तम श्लोक पदाब्ज विट्टलम प्रेमाश्रलेशे उपमे हयन्मुहुः प्रेम उपरुत्तागिल वर्ण निर्गमो नैवाशकत्तम रसमेडितम चिरम तदा समादाय मनो महेशयः पपाश एतत्र प्रतिलप्तवाघसो यम सर्वेन्द्रिय वाक्यवर्तनम जगत्पुरम सात्वत शास्त्र विग्रहम चतुर्वेदवाच आजित जितः सममतिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्ते अभि च भजता अहमात्मनां य आत्मदो अधिकरणः तवैभवः कलहो भवन् जगदोदयस्थिति लयादीनि स्वसुजस्ते हंसंसस्तत्र मृषा स्पर्धन्ते पृथक् अभिमत्याः परमाणु परम महदोस्त्वम् अत्यन्तान्तरवर्ति त्रयविदरः आदावन्ते अपि च सत्प्राणं यत्र तदेव अन्तराले अपि शित्यादिभिर्येष इलावृत सप्तभिर्दशगुणोत्तरैर् आण्डकोशः यत्र पदत्यनुकल्पः सहाण्डकोटिकोटिभिः तदन्तः विषयतृषो नरपसवो य अवासदेः विभूतिर्न परमस्त्वां तेषाम् आशिष ईशः तदनु विनश्यन्ति यदा राजकुलं गाम अधियस्तयि रचितान् फलमरोहन्ति यतः कम्बबीजानि नानात्मन्य अगुणमये गुणगणदुःस्य तन्तुजालानि जितमजित ततः भवतः यताः बाहवदं धर्मम् अनवत्यं निष्कञ्चन ये मयः आत्मरामः यमुपासदेः अपवर्गाय यशममदिर्न यत्र नृणां त्वम् अहमिति मम जवेदि च यतन्यत्र विषमदीया रचितो यः स ह्यभिषिक्तः सहिष्णुर् आधर्मबहुलः कक्षेमः निजपरयोः कियानतः स्वपरद्रोह धर्मेण स्वद्रोहात् नवकोपः परसंपीडया च तथा धर्मः न व्यभिचरति तवेक्षः यया ह्यभिहितः बाहवदो धर्मः स्थिरचरः सत्त्वगतं वेषु अपृथक्तयोः यमुपासते त्वार्याः न हि भगवन्नाघटितमिदं त्वत्तर्शनान्तॄणाम् अखिल पापक्षयः यन्नाम सकृत्यश्रवणात् पुल्कसुखो अपि विमुच्यते संसारात् अद भगवान् वयमदनः त्वत् अवलोक परिभ्रष्टाशयमला सुरऋषिणः यत्वदितं दावकेन पदमुञ्जतः भवति विदितमनन्तः समस्तमदभः जगदात्मनः जनेर्हा चरितं विज्ञाप्यं परमकुरुः केयदेवः स विदुरिवः स्कत्योदिः नमस्तुभ्यं भगवतिः सकलजगत्स्थितिलयोदयेशाय दुरवसितात्मगतिः हेतुयोगिनं विदः परमहंसाय यं वै स्वसन्तमनु यस्य सुजः स्वसन्ति यं च हिदानमनु चित्तय उच्चगन्ति भूमण्डलं शस्यपायति यस्य मुत्ने तस्मै नमः भगवते अस्तु सहस्रमुत्ने शिशुवाच संस्कृतः भगवन् एवम् आनन्दस्तम् अपाशद विद्यातलपदे में प्रीतिश चित्रखेदम गुरुत्वः श्रीभगवानुवाच यन्नारदाङ्गिरोप्यं ते व्याहृतं मे अनुशासनं संसिद्धासि तया राजन् विद्ययः दर्शनाश्च मे अहं वहि सर्वभूतानि बोधात्मबोधपावणः असप्तब्रह्म परं ब्रह्म ममो मे शाश्वती तनु लोके विदितम् आत्मानं लोकं चात्मनि सन्ततम् अवयं च मया व्याप्तमयः चैव वयं कृतम् यदा सुसुप्तपुरुषो विश्वं पश्यति चात्मनि आत्मनं वेगदेशस्तम मन्यते स्वप्नबुद्धितः एवं जागरणादीनि देवस्थानानि नाक्षात्मनः मायामात्राणि विज्ञायः तत् द्रष्टारम परं स्मरेत् येन प्रसक्तपुरुषः स्वापं वेदात्मनस्ततः सुखं न निर्गुणं ब्रह्म तमात्मानम् अवेहि माम् अभयं स्मरतवं सह प्रस्वापप्रतिबोधयोः अन्वेदिः व्यतिरिच्येत् तज्ज्ञानं ब्रह्म तत्परम् यदेतत् देशपदमं पुंसः भवद्भावं वृन्नमात्मनः तदा संसार यतस्य देहादेहो हृदयर्मितिः तत्तेहमानुषं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न बुध्येत न क्वचित् चमम् आप्नुयात्
स्मृत्यहायं परिक्लेश ततः फलविपर्ययम् अभयं चाप्यानिहायं संकल्पात् विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वादे तम्बति क्रियः ततो अनिवृत्तिर अप्राप्तिर दुःखस्य च सुखस्य च एव विपर्ययं भूत्वा दृढं विज्ञाभिमानिनाम् आत्मनश्च कथिं सूक्ष्मस्थानत्रय विलक्षणां दर्शसुधाभिमात्राभिर्नैर्कुलकः स्वेन तेजसः ज्ञानविज्ञानसन्तुष्टो मद्भक्तः पुरुषो भवेत् एतावनेव मनुजर योगनैपुण बुद्धिभिः स्वार्थः सर्वात्मनज्ञयो मत्परात्मैकदर्शनं त्वमेतच्छ्रुतयः राजन् अप्रमत्तो वचो मम ज्ञानविज्ञानसम्पन्नो धारयनासु सिद्ध्यसि शिशुवाच आस्वास्य भगवान् इत्थमचित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततच्छन्द तदे हरिः श्री हरि नमः शरण शरण नमः गोविकार्जुनस्मरण गोविंद गोविंद अद शब्दमदसो अद सप्तदशोऽध्यायः शिशुवाच यदच्छान्दर्हितो आनन्दस्तस्यै कृत्वा दिशो नमः विद्याधरश्चित्रकेतुश्चचार गगनेचरः सलक्षम वर्षलक्षणाम् अव्याहद बलेन्द्रियः स्तूयमानः महायोहि मुनिभिः सिद्धचारणैः कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमेश्वरम् एकदासविमानः विष्णुदत्तेन स्मस्पतः हरिशं तत्रुषे कच्चन परितम सिद्धचारणैः आलिङ्क्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्यः जहास्वच्चैस्तदन्तिके चित्रकेतुर्वाच आलिङ्क्याङ्गीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्यां जहास्वच्चैस्तदन्तिके चित्रकेतुर्वाच एष लोकगुरु साक्षात् धर्मं भक्त शरीरनम अस्ति मुख्यं सभायां वै मिथुनी भूय बाध्यया जडाधरस्तेव्रतपः ब्रह्मवादी सभापतिः अंगीकृत्य श्रियं चास्ते गतगृहे प्राकृतो यदा प्रायशः प्राकृतश्चाभिः स्त्रियं रहसि बिप्रदि अयं महाव्रततरो विवर्ति सदसि स्त्रियं श्रीशुवाच भगवानपि तच्छ्रुत्वः प्रहस्यागतधीर्नृप दृष्टिं बभूव सदसिः सप्याश्च तदनुव्रताः इत्यतत्वेद्य विदुषि ब्रुवाणिः बह्वसोपणं वृषाह देवी दुष्टाय निर्जितात्मा अभिमानिने पार्वतीवाच अयं किमदनः लोके शास्तः तन्ततरप्रभो अस्मभिधानं दुष्टानं निर्लज्जानं च विप्रकृते नैवेद्य धर्मं बलः किल पद्मयोनि न ब्रह्मपुत्र प्रकरणार्थात्यः न वै कुमारः कपिलः मनुष्य येनः ईषदन्त्य अधिवर्तिनं हरम् येषाम् अनुत्यय पदाब्जयुग्मं जगद्गुरम मंगलमंगलम स्वयं यशत्रबन्त परिभूय सूर्यन् प्रशास्ते दृष्टस्तदयं हि दण्ड्यः नायमर्हति वैकुण्ठं पादमूलोपसर्पणं सम्भावितमदिः स्तब्धः साधुभिः अर्जुपासितम् अदपापि यसिं योनिम् आसुरिं याहि दुर्मते यदेह भूयो महदं न कर्तापुत्र किल्बिषं नायमर्हति वैकुण्ठ पादमूलोपसर्पणं संभावितमदिः स्तब्धः साधुभिः पर्युपासितम् अदपापि यसिं योनिमासुरीं याहि दुर्मते यदेह भूयो महदं न कर्तापुत्र किल्बिषं शिशुवाच एवं शब्दश्च चित्रकेतुर्विमानात् अवरुह्य सः प्रसादयामास सदिममुत्ना नम्रेण भारत चित्रकेतुर्वाच प्रतिगृह्णामि ते शापम् आत्मनः अंजलिनाम्बिके देवर्मत्याय यत्प्रक्तम पूर्वदिष्टं हि तस्य तत् संसारचक्र एतस्मिन् जन्तुर् अज्ञानमोहितः राम्यं सुखं च दुःखं च भुङ्क्तः सर्वत्र सर्वतः नैवात्मना न परश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारमन्यते अप्राज्ञ आत्मानं परमेव च गुणप्रवाहयेतस्मिन् कः सापः कोन्मनुग्रहः क स्वर्गो नरको को वा किं सुखदुःखमेव वा सुखदुःखमेव वा एकः सृजति बोधारिः भगवान् आत्ममायः येषां बन्धं च मोक्षं च न सुखं दुःखं च निष्कलः न तस्य कश्चित् प्रदीपो न ज्ञादिबन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखे न रागः कुतयेव रोषः
तदापि तच्छक्ति यशर्क येषां सुखाय दुःखाय हिताय बन्धाय मोक्षाय च प्रत्यजन्मनः शरीरनाम संस्कृतये अवकल्पते अध प्रसादेन त्वं सावमोक्षाय भामिनेः यन्मन्यस्य असादुक्तं मम तक्षणं यदां सति शेषुवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्तमः जगाम स्वभिमानिनः पश्यतः स्मयदोस्तयोः ततस्तु भगवान् रुद्रः रुद्राणीमिदमब्रवीत् देवर्षितैत्यसिद्धानां पार्षदानां च शृण्वतां श्रीरुद्रवाच दृष्टवत्यसि स्वशोणिः हरिरद्भुतकर्मणः माहात्म्यं वृत्त्याणां निःस्पृहाणां महात्मनां नारायण परा सर्वेण क्वदश्चनः बिभ्यति स्वर्गाभवनरकेषु अभि तुल्यार्थदर्शिनः देहिनं देहसंयोगात् त्वन्त्वानीश्वरलीलया सुखं दुःखं हृदिर्जन्म सावानुग्रह एव च अविवेककृत संसो ह्यर्थभेद इवात्मनि गुणदोषविकल्पश्च विदेव सजीवत्कृतः वासुदेवे भगवति भक्तिमुत्पहतां दृढं ज्ञानवैराग्यविर्जनमन्यः कश्चित् व्यभाषयः नाहं न कुमार नारदो न ब्रह्मपुत्र मणिय सुरेशः पितामहः यस्येहिदम् अंशकांशका न तत् स्वरूपं प्रदगीषमाणिनः न ह्यस्यास्ति प्रियः कस्य न प्रियः स्वपरो अभिवा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चाय महाभागः चित्रकेतुः प्रियाणुकः सर्वत्र समदृक् शान्तो ह्यहं चैव अच्युतप्रियः तस्मान्न विस्मयकार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु शिशुवाच इति श्रुत्वा भगवतः शिवस्य उमा अभिभाषितं बभूव शान्तिः राजन् देवीः विगतविस्मया इति भागवतो देव्यः प्रतिसप्तम् अलन्तमः मूर्ता सञ्जगृहे शापं एतावत् साधुरक्षणं जग्ने त्वाष्टुर्दक्षिणाक्तं दानवीं योनिमाश्रितः तत्र इत्यपि विख्यातो ज्ञानविज्ञानसंयुतः एतत् सर्वम् आख्यातं यन्मां त्वं परिपृच्छसि तत्रस्य आसुरजातेश्च कारणं भगवन्मदेः यदि कासमेमं पुण्यं चित्रकेतुर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धात् विमुच्यते ये एतत् प्रादुत्थाय श्रद्धया वाक्यत पठेत् इतिहासं हरिं स्मृत्वा स याति परमं गतिं श्रीहरे नमः शरणं गोपिकाचरणस्मरणं गोविन्द अथ अष्टादशोऽध्यायः श्रीशुकोवाच दशस्तु पत्नी प्रसवितुः सावित्रं व्याहृतिं सुत्रयम् अग्निहोत्रं पशुं सोमं साधुर्मास्यं महामहान् चित्रभगस्य भाज्याङ्ग महिमानम विपुं प्रभुम आशिषं च वरारोहं कन्यां प्रासूति सुप्रताम राधुकुहुः सिनीवार्हि राहाचाणु मध्यस्तथा सायं दर्शमद प्रातः पूर्णमासम् अनुक्रमात् अग्निपुरुष्यान्नादत् पर्यायाम समनन्तरः च शनिवर्णस्यासीत् यस्यां जातो भृगुपुनः वाल्मीकिश्च महायोगी वाल्मीकिः अभवत् किल अगस्त्यश्च वसिष्ठश्च मित्रवर्णयो ऋषि वेदशिशिचदुः कुम्भे पूर्वस्यः सन्निधौ उत्तरतम रेवत्यमित्र उत्सर्गम् अरिष्टं विपुलं व्यदत् पैलम्यामिन्द्र आदत्तं त्रीन् पुत्राणि दीनः श्रुतम जयन्तं ऋषभं तादः तृतीयं मेढुषं प्रभुः गुरुक्रमस्य देवस्य माया वामनरूपिणः केतु पद्यं बृहस्पतिः दस्यासन् स्वोपघातयः तत्कर्मगुणवीर्याणिः काश्यपस्य महात्मनः पश्चात् वक्ष्यामहे आदित्यं यदा वावददारः अध कश्यपताय अदान दैतयान कीर्तयामि ते यत्र बाहवद श्रीमान् प्रह्लादः परिरेव च तिथे त्वावेव दायदोः तैत्यतानव वन्तितौ हिरण्यकशिपुर्नामः हिरण्याक्षश्च कीर्तितौ हिरण्यकशिपुर्भार्या कयादुर्नाम दानविः जम्बस्य तनया दत्तः सुशिवे चतुरसुतान् सम्राद प्राकाणुरादं प्रह्लादम् एव च तत् स्वसा सिम्मिका नाम प्राहुम विप्रचितापहृत् शिरो अहरत्यस्य हरिचक्रेण पिबदामृतं सम्भ्रातस्य कृतिर्भार्यासूद पञ्चजनं ततः राधस्य तमणिर्भार्यासूद पादाभिमिल्वलं य अगस्त्याय त्वदितये पेचे पादाभिमिल्वलः अनुह्रातस्य सूर्म्यायां बाष्कलो महिषस्तथा विरोचनस्तु प्रह्लादिर्देव्यास्तस्य अभवत् बलिः
बाणचेष्टं पुत्र सदम आसनायां तदा अभवत् दस्यानुभवः सुश्लोक्यः पश्चादेवाभिदास्यते बाण आरत्य कृशमलेभे तत्कणं मुख्यदां यत्पार्श्वे भगवान् आस्ते ख्यात्यापि पुरबालकः मरुतश्च तिथिः पुत्रश्चत्वारिंशन्नवादिकः द आसन्न प्रजा सर्वे नीता इंद्रेण सात्वताम् अजोच कदंत आसनं भावम् अबोह्योत्पत्तिकम् नरगुरु अबोह्योत् भावम् अबोह्योत्पत्तिकम् पुरो इंद्रेण प्रापितः सात्म्यं किं तत्साधु कृतं हितैः इमे सत्य तदे ब्रह्मन् ऋषयो हि मया सह परिज्ञानाय भगवस्तन्नः व्याख्यातमर्हति स आर्कसि सुदवाच तत्विष्णुराधस्य वादरायणवचो निसंज्ञातुदम् अल्पमर्थवत् सवाच्यन् सन्निवृतेन चेतसा जहादसन्नाय सत्रायन सर्वदर्शनः शिशुवाच हतपुत्रातिथिः सक्रपाणि शिशुवाच हतपुत्रातिथिः चक्रपाष्णिग्राहेण विष्णुना मन्युना शोकदीप्तनः ज्वलन्तः पर्यचिन्तयत् हदनः प्रातहन्तारम् इन्द्रियारामम् उल्पणम् अक्लिन्न हृदयं पापं खादयित्वा शये सुगम प्रेमविट्टभस्मसंज्ञा आसीत् यस्य सा अभिहितस्य च बोधकृतकृते स्वात्तम किं वेद रियो यदः आशासानस्य आस्यदम ध्रुवम् उन्नतचेतसः मदशोषक इन्द्रस्य भूयात्येन सुतो हि मे यदि पावेन स भर्तराचारा असकृतप्रियं शुश्रूषयानुरागेण वर्षयेन तमेन वै च भक्त्या परमया राचन मनोक्चेत् वल्कुभाषितिः मनोचक्रः भावक्त्यः सुस्मिताभाङ्गवीक्षणैः एवं श्रिया जडीबोधः विद्वानपि वितक्तया बाढमित्याह व्यवसः न तच्चित्रं हि योषितिः उलक्यैकान्तबोधानिः बोधान् यादव प्रजापतिः श्रियं चक्रेस्पदे हर्तम यया पुंसां मदिकृता एवं शुश्रूषितस्ताद् भगवान् कश्यप स्त्रिया रहस्य परमप्रेतः तिथिमाहाभिनन्त्य च कश्यपवाच वरं वरय वामरः प्रेतस्ते अहमनिन्दिते स्त्रिया पत्तरि सुप्रेतिः कः कामैः चागमः पतिरेव हि नारिणम दैवतं परमं स्मृतं मानससर्पपोतनं वासुदेव श्रियपतिः स एव देवतालिङ्गे नामरूपविकल्पितैः युज्यते भगवान् पुंभिः स्त्रीभिश्च पतिरूपतृक् दस्मपतिव्रता नरः शयस्कामः सुमत्यमे यजन्ते अनन्यभावेनः पतिमात्मानं ईश्वरं स्वहं त्वयाच्युतं ततः तृक्भावेन भक्तितः ततः सम्पादिः कामम् आसीदीनां सुदुर्लभम् तिद्रुवाच वरदो यदि मे ब्रह्मण पुत्रमन्त्रहणं वृणेः अमृत्यं मृतपुत्राहं येन मे कादितौ सुतौ ऋषिमे तत्पशोः भवणः पञ्चतप्यते अहो आधर्म सुमहानत्य मे समुपस्थितः अहो अत्यन्द्रियाराम योषन्मय्यः मायया विहेदचेदकमणः प्रतिशय नरके ध्रुवं को अधिक्रम अनुवर्तन्त्याः स्वभावं इह योषितः दिग्माम वदापुतं स्वात्तः यतहमत्वजितेन्द्रियः शरत्पद्मोत्सवं वक्त्रमदश्चः श्रवणामृतं तदिकं सर्वतारापम श्रीणां को वेद चेष्टितं न हि कश्चित् प्रियः स्त्रीणाम् अञ्जसा स्वाशिषात्मनां पदिं पुत्रं प्रातरं बहक्नन्त्यर्थे गादयन्ति च प्रतिश्रुतं तथा मिधिः वशस्तन्न मृषा भवेत् पदं नार्हति चेन्द्राभि तत्रेदम् उपकल्पते यदि सञ्जन्ते भगवान् मारीचः गुणनन्तर उवाच किञ्चित् विविधात्मनं च विगर्हयन् कश्यपवाच पुत्रस्ते भविता पुत्र इन्द्रः देवपान्तवः संवत्सरं ऋतमेदमयत्यञ्चो दारयिष्यसि पितृवाच दारयिष्य व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चेह निषिद्धानि न व्रतमप्नन्ति यानि तु कश्यपवाच न हिंस्यात् पुनर्जातानि न सवेन्नान्तरं वदेत् न चिन्त्यान् नहरोमाणि
न स्पृशति यत् अमंगलम नाप्स्या स्नायान् न कुप्यतः न संभाषेत दुर्जनैः न वसिदादौदवासः सजं च वितृतं क्वचित् वचष्टं चण्डिकान्नं च सामिषं वृषला हृदम वञ्चितो दक्त्यया दष्टं पिबेत् अञ्जरणात्वभः वचष्टस्पृष्ट शरण संध्यायां मक्तमुत्तजः अनुचिता संजदं वं नासं वेद बहिश्चरेत् नादौदपाद प्रयत नात्रपान्नो उदक्षिराः सैदनावरं नान्ये न नक्नो न च सन्त्ययोः तौदवासः सुचिर् नित्यं सर्वमङ्गलसंयुतः पूजयत् प्रातराशात् प्राग्गो विप्रान् श्रियम् अच्युतं श्रियो वीरवधिश्चाच्यत् स कन्द बलिमण्टनैः पदिं चाच्योपदिष्टेद ध्यायत् कोष्ठकदमच्छदं सांवत्सरं पुंसवनं व्रतमे दत्त अभिप्लुतं धारयिष्यसि चेत्तुभ्यं चक्रः भविता सुतः पाणिमिति अभिप्रत्यादतिथि राजन महामणः काश्यपं गर्भमादत्त व्रतं चाञ्चो तदा रसा मातृषु असुरभिप्रायमेन्द्र आज्ञायमाणद शुश्रूषणेन आश्रमस्तां तिथिं पद्य चरत् कविः नित्यं वनात् समरसः फलमूल समेत कुशान् पत्राङ्गुरं मृदो अवस्थः काले काले उपाहरत् एवं तस्य व्रतस्थाय यदक्षेत्रं हरेन्द्रवः प्रेप्सः पद्य चरत् जिग्मो मृगहेव मृगाकृतिः नात्यगच्छत् तदक्षेत्रं तत्पराद महीपदे चिन्तां तीव्रं गद शक्रः तेनमेह स्यात् चिवं तिह एकदास तु सन्ध्यायाम् उच्छष्टः तदकर्षितः अस्पृष्टवाद्य दौदाङ्ग्रहे सुष्वापः विधिमोहिताः अस्पृष्टवाद्य दौदाग्रेः सुष्वापः विधिमोहिता लब्ध्वा तदनन्तरं शक्रः नेत्रापहृतचेतसः यदि प्रविष्टोद्रम योगेशो योगमायः सगतः सप्तता गर्भं प्रज्वलः कनकप्रभं निजन्तं शब्दैकैकं मा रोदिरिति तान् पुनः जयतमोच्च पाठ्यमानः सर्वैः प्राञ्चलिको नृप न जिघांससि किमेन्द्र प्रादुरो मरुतस्तव मावेष्ट प्रादुरो मह्यं योऽयमित्याह कौशिकः अनन्यभावान् पार्षदान् आत्मनः मरुदं गणान् नममानः तिथिकल्पः श्रीनिवासानुकम्पया बहुधा कुलसक्षुण्णो द्रौण्यस्त्रेण यदा भवान् सकृतिष्ट्वा आदिपुरुषं पुरुषो यादि साम्यतां संवत्सरं किञ्चिदोणं तिथ्या यत् हरिरर्चितः सजूरिद्रेण 50 देवास्तेः मरुदो अभवन् व्यवोक्य मातृदोषं ते हरिणः स्वमुपाकृताः तिरुत्थाय ततृषेः कुमारानलप्रभान् इन्द्रेण सहितान् देवीः पर्यदुष्यत् अनिन्दिता अत्यन्तमाह तदाहम् आदित्यानां भयावहम् अवत्यमिच्छन्त्यचरं यदमेतत् सुदुष्करम् एकसङ्कल्पितपुत्र शब्दापवन् कथम् यदि ते विदितं पुत्र सत्यं कथय मां वृषा इन्द्रोवाच अम्बदेहं व्यवसिदन् उपदार्यागतो अन्तिकं लप्तान्तरो अचितं गर्भम् अर्थपुत्रिर्न धर्मवित् हृदय में सप्ततः गर्भ आसन्न शब्द कुमारकः देवः चैकैकसो वृक्नः शब्दतः नापि मम्रिरे अधसत्त परमाश्चर्यं प्रेक्ष्यात्यवसिदं मया महापुरुषभोजायः सिद्धिः काप्यानुषङ्गिनी आराधनं भगवती कमणः निरासः वेदनेच्छन्त्यपि परं ते स्वार्थकुशला स्मृताः आदत्यात्मप्रदं देवं स्वात्मानं जगदीश्वरं क्व प्रणीते पुनः पुतः स्यान्नरके अभियत् तदिदं मम दौर्जन्यं वाडिसस्यं महीयसि शान्तमर्कस्य मातस्त्वं दृष्ट्या गर्भो मृदोत्थितः शिशुवाच इन्द्रस्त्वयाप्यानुज्ञातः शुद्धभावेन दुष्टयः मदद्भिः सगतां दत्त्वा जहाम त्रिदिवं प्रभुः
एवं ते सर्वमाख्यादम यन्मां त्वं परिपृच्छसि मंगलम वरदम जन्म किं भूयः कथयामि देहे। श्री हरे नमः शरण शरण नमः गोपिका जमन स्मरण गोविंद गोविंद। आदि एकोनविंशत्यः श्रीराजवचन प्रथम पुंसवणं ब्रह्मन् भवतः यत्त्वदीरितम तस्यः वेदमिच्छामि येन विष्णुः प्रसीदति। शिशुवाच शुक्ले मार्गशिरे पक्षे योषित भर्तुरानुज्ञया आरभेद व्रतमदन् सर्वकामिकम् आदितः विषम्यमर्तं जन्मः ब्राह्मणान् अनुमन्त्र्यच्च स्नात्वा शुक्लतटे शुक्लः वसितालङ्कृत अम्बरे पूजयत् प्रातरासात् प्राक् भगवन्तं श्रेयासः अलं ते निरपेक्षायः पूर्णकाम नमोस्तुते। महाविभूतिपतये नमः सकलसिद्धये यदा त्वं कृपया बुद्ध्या तेजसा महिनौजसा दृष्टयेश गुणैः सर्वैस्ततो असि भगवान् प्रभुः विष्णुभक्ति महामाये महापुरुषलक्षणे प्रियेदात्मे महाबाह्य लोकमातर् नमोस्तुते। ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सह महाविभूतिभिर् बलि उपहरणानीति अनेनाहरहल मंत्रेण विष्णुरावाहनार्घ्यपत्योपस्पर्शन स्नान वासोपवीत विभूषण कंद पुष्पधूप दीपोपहाराद्योपचारांश्च समाहित उवाहरेत् हविष्यसंतो जह्यात् अणले द्वादशाहुतिः। ओम नमो भगवते महापुरुषाय महाविभूतिपतये स्वाहेति। श्रियं विष्णुं च वरदौ आशिषां प्रभवावुपौ भक्त्या सम्भोजयन् नित्यं यदि चेत् सर्वसम्पतः प्रणमेत् दण्डवत् भूमौ भक्तिप्रक्वेण चेतसा दशवारं जपेन् मन्त्रं ततः स्तोत्रमुदीरयेत् एवं ते स्वस्य विभो जगतः कारणं परम इयं हि प्रकृतिः सूक्ष्मा माया शक्तित्रत्यया तस्य आदिस्वरः साक्षात्त्वमेव पुरुषपरः त्वं सर्वयज्ञः युज्येयं क्रियेयं बलभुक् भवान् गुणव्यक्तिरियं देवी व्यञ्चको गुणभुक् भवान् त्वं हि सर्वशरीर्यात्मा श्री हे शरीरेन्द्रिय आशया नाम रूपे भगवती प्रत्ययस्तम् अपार्शयः यदा एवं त्रिलोकस्य वरदः परमेष्ठिनः तदा न उत्तमश्लोक सन्तु सत्यमहाशिषः इत्यविष्टो य वर्धम श्रीनिवासं श्रियासः तन्नित्सार्योपहरणं तत्त्वा आचमनम् अर्चयेत् ततस्तवेद स्तोत्रिणः भक्तिप्रक्वेण चेतसा यज्ञश्रेष्ठम् अवक्राय पुनरप्यार्चयेत् हरिम् पदिं च वर्या भक्त्यः महापुरुषचेतसा प्रियस्तैस्तैर्भुवनमयत् प्रेमशीलः स्वयं पतिः विप्रयात् सर्वकर्माणि पत्न्यः उच्चावचानि च कृतमेकतरेणापि तम्बत्योरुपयोरपि पत्यं कुर्यात् अनर्हायाम पदिरेदत् समाहितः विष्णुपदमिदं बिभ्रन्न विहन्यात् कथञ्चन विप्रास्तयोः वीरपति स गन्धबलिमण्डनेः अर्चेत् अहरहर भक्त्या देवं नियममास्थितः उत्वासुदेवं स्वेताम्निः तन्निवेदितम् अकृतः आद्यतात्मविशुद्ध्यर्थम सर्वकामत्तये तथा एतेन भोजाविदः मासानत्वादशाहायनं यत्वादो उपचरेत् सात्विक कार्तिके चरमे अहनि स्वभूते उपस्पृश्य कृष्णमप्यर्च्य पूर्ववत् पयश्वदेन जुह्यात् चरुण सह सर्विषा यज्ञविधानेन द्वादशी वाहुति पतिः आशिष शिरसा आदाय यजहि प्रीतिः समीरितः प्रणम्य सरसा भक्तिः कुञ्चितः तथानुज्ञया आचार्यमकृतः कृत्वा वाक्यतः सगपन्तुभिः तत्पत्निः चरो शेषं स्वप्रजस्त्वं सुसौभगम् एतच्चरित्वा विधिवत् व्रतं विभो अभिप्सितार्थं लभते पुमानिः स्त्रीत्वेतत् आस्ताय लभेत सौभगम् श्रियं प्रजां चैव पदं यशो गृहम् अन्य च विन्तेत समग्रलक्षणं वरन्तु वीर हतिकिल्बिषागतिं यदा प्रजा चैव सुता धनेश्वरिः सुदुर्भगा सुभगा रूपम् आक्रियम् विन्तेत् विरवा विरजः विमुच्यते य
आमया इंद्रिय कल्पदेहम आमया इंद्रिय कल्पदेहम एतत् पठन् आप्यते च कर्मण्य अनंत तृप्तिः पितृदेवतानां दृष्टा प्रयच्छन्ति समस्तकामान् होमावसाने उदबक् श्रीहरिश्च राजन्महन्मरदं जन्म पुण्यम तिथिर्वृतं चाभिहितं महत्ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्रं पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसवनव्रतकथनं नाम एकोनविंशत्यः इति षष्ठस्कन्धः समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः शर्वणे नमः श्री हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सीतापते राम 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 ಇದರ 6 ಸ್ಕಂದ ಪೂರ್ತಿ ನಡೆಯುತ್ತೆ. सीतापते राम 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 राम। श्री रामनाम संकीर्तन की जय। आंजनेय स्वामी की जय। श्रीमद् भागवत भगवान की जय। गोपिका अर्चना गोविंद गोविंद। सकल साधुमणि की जय। राम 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 राम। इवे கொஞ்சம் இடைவெளி விட்டு அப்ப பாராயணம் பண்ணலாம். ராம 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 ராம.